इन्द्रम् ऋत्रञ्जग्निवागम् संमृतोऽभिप्रावेतन्दसगेतम् वै मृधम् पूर्णमासेनैषोपाहतयद्वै मृधः पूर्णमासेन निर्वाप्य भवति मृधदेवतेन यजमानोपहत इन्द्रो वृत्रकम् हत्वा देवताभिश्चेन्द्रियेण चव्याद्यतर्गेतमाज्ञेयमष्टाकपालम ्यायामपश्यतेन्द्रम् दधितम् निरवभत्तेन वैद देवतास्येन्द्रियम् चावारुन्धयदाग्नेयोष्टाकपालो मालास्यायाम् भवत्तेन्द्रम् दधि देवताश्चैव तेनेन्द्रियम् जगजमानोपरुन्ध इन्द्रस्य वृत्रम् जग्नुर इन्द्रियम् वीर्यम् पृथिवीमनव्याक्षत्तदोषधयो वीरुधो भवान् स प्रजापतिमुपाधावद्भृत्रम् मे जघृड इन्द्रियम् वीर्यम् पृथिवेमनव्यारक्तदोषधयो वेरुधो भूपण्यति स प्रजापतिः पशून प्रवीतेतदस्मै सन्नह्यते धियत्पशवमोषधेभ्योऽध्यात्मा समनयन्तत्प्रत्यदुहनयत्समनयन्तत्सान्नायत्वञ्यत्प्रत्यदुहन्तत्प्रतिधुष्टकम् समनयधप्रत्यदुःखन्नतुमयश्रयदयित्यब्रवीदेतदस्मै श्रुतम् कुरुतेत्यब्रवीतदस्मै ब्रवीदेतदस्मै दधि कुरुतेत्यब्रवीतदस्मै दध्य कुर्वन्तदेनमधिनो तद्दध्नो दधित्वम् ब्रह्मवादिनो वदन्ति दध्नः पूर्वस्यावदेयम् दधिः पूर्वम् क्रियदयित्यनाधृत्य तच्छलस्यैव पूर्वस्यावद्येदिन्द्रियमेवाद्यम् वीर्यग्र श्रुत्वा दध्नो परिष्टाभ्युनो दिगथा पूर्वमुपैधिगत्पूतिकैर्वान्नवल्के सौम्यम् तद्यक्वलेराक्षसम् तद्यत्तण्डुलैर्वैश्वदेवम् तद्यराधञ्चलेन मारुषम् तद्यद्रध्नादक्षेदत्वायाग्निहोत्राक्षेषणमभ्यातनग्नियज्ञस्यन्द्रत्यायन्द्रो वृत्रकम् हत्वा पराम् परावतमगच्छत पाराधविमन्यमानस्तम् देवता प्रैषमेच्छन् ब्रवेत् प्रजापतिर्यः प्रथमो न विन्दलितस्य प्रथमम् भागधे गमिलितम् पितरोऽन्वविन्दम् तस्मात्भ्यः पूर्वेद्य प्रियते सोमावास्याम् प्रत्यागच्छत्तम् देवा अभितमगच्छन्तामा वै नोद्यवसुवसतीन्द्रो हि देवानाम् वसुतमावास्यायामावास्यत्वम् ब्रह्मवादिना वदन्ति किम् देवत्यगम् सान्नाय्यमिति वैश्वदेवमिति ब्रूयाद्यष्पेहितद्देवा भागधेयमभिसमगच्छन्त्यथो खल्वैन्द्रमित्येव ब्रूयादिन्द्रम् वावते तद्भिजन्तोऽभिगमगच्छन्तेति ब्रह्मवादिना वदन्ति सत्त्वेदर्शपूर्णमासौ यजेतये नौ सेन्द्रौ यजेतेति वै मृधः पूर्णमासेऽनुनिर्भाप्यो भवतिरेण पूर्णमासस्येन्द्रैन्द्रम् दध्यमाभास्यायान्तेनामाभास्यासेन्द्राय एवम् विद्वान्दर्शपूर्णमासौ यजतेन्द्रावेवै नौ यजते स्वस्मायी जानायवसीय भवति देवा वै यज्ञे कुर्वदसुरा कुर्वदते देवा एतामिष्टिमपश्यन्नाज्ञा वै स्तमेकादशकपालकुम् सरस्वत्ते चलकुम् सरस्वते चलन्ताम् पौर्णमातकम् सर्गस्थाप्यानुनिरवपन्ततो देवाभवन् परासुरायो भ्रातुर्व्यभान् स्यात् स पौर्णमातकम् सर्गस्थाप्येतामिष्टिमनुनिर्वपेत् पौर्णमासे नैव वज्रम् चातुर्याय प्रभृत्याज्ञा वैष्णवेन देवताश्च यज्ञम् च भ्रातृव्यस्य वृन्दे मिथुनान् पशून् सारस्वताभ्याम् यावदेवास्यात्सर्वम् वृन्दे पौर्णमासीमेव यजेत भ्रातृव्यभान्नामा
्याप्याति सागम ौदंबरवोर्वशवोर्जैवास्माकोर्जम् पशोरवरुन्धे नागदश्रेर्महेन्द्रञ्जयदत्रयो वे गदश्रयश्वान्द्रामणिराजन्यस्ते धाम् महेन्द्रो देवतायो वे स्वान् देवतामति यजते प्रस्पादे देवता गेत्यवतेन पराम् प्राप्नोति पापीयान् भवति संवत्सरमिन्द्रम् यजत संवत्सरम् प्रसन्नाभिस्वैवेनम् देवतेभ्यमानाभूत्यायम् देवजीयान् भवति संवत्सरस्य परस्तादग्नये व्रतपदये पुराणादमष्टाकपालम् निर्वपेत् संवत्सरमेवेनम् वृत्रम् जग्निवागम् समग्निर्व्रतपदर्व्रतमालम् भयति ततोऽधिकामञ्जयेता नासो मया जीतन्न येतनागतम् वा एतस्य पर्योगो सो मया जीयत सो मया जीतन्नयेः परिमोषगेव सोऽतम् करोत्यथो परैव शिक्ष्यते सो मयाद्येव सन्नये पयो वे सोमः पयस्तान्नाय्यम् पयसैव पय आत्मन्धत्ते विवागेतम् प्रजया पशुभिरर्थयति वर्धयत्यस्य भ्रातुर्व्यङ्ग्यस्य हविर्निरक्तम् पुरस्ताः चन्द्रमा अभ्युदयचित्रे धातन्दुलानि विभजे मध्यमाश्चित्तानङ्गणे धात्रे पुरोषाशमष्टाकपालम् कुर्याद्येष्ठास्तानिन्द्राय प्रधात्रे रथग्निष्ठलिङ्गेष्ठास्तानविष्टमेशमिविष्टाय सिते जलमग्निरेवास्मै प्रजान् प्रजनयति वृद्धामिन्द्रः प्रयच्छति यज्ञो वे विष्णः पशवस्य यज्ञ एव पशु प्रतिष्ठतिनद्वेदेतयत्पूर्वया सम्प्रतियजेतोत्तरया सम्वत्कुर्याद्युदुत्तरया सम्प्रतियजेतपूर्वया सम्वत्कुर्यान्नेष्टिर्भवदिनयज्ञस्तदलक्लेदमुक्षपगर्भो जागतयेकामेव हि जेतप्रगर्भोऽस्य जागतेनादृत्य तद्वे एव यजेतयज्ञमुखमेव पूर्वया लभते यजदमुत्तरया देवता एव पूर्वया वरुन्धरि इन्द्रियमुत्तरया देवलोकमेव पूर्वया विजयति मनुष्य लोकमुत्तरया भूयतो यज्ञकृतोनुपैर्येधावे सुमनानामेत्तर्यमद्येधानम् पश्चाच्चन्द्रमा अभ्युदेत्यस्मिन्नेवात्मै लोकेऽर्धुकम् भवति दाक्षायण यज्ञेन तु भर्गकामो यजेत पूर्णमासे सन्नरेन्मैत्रावरुण्यामिक्षयामाभास्यायान्यजेत पूर्णमासे वै देवानागम् सुतस्तेषामेतमर्धमासम् मृसुतस्तेषाः मैत्रावरुणी वशामाभास्यायामनोबन्ध्यायत्पोर्वेद्यजदेवेति मेव तत्करोति यद्वत्सारपाकरोति सलोहविद्धाने एव संविनोति यद्यजते देवै देव सुत्यागम् सम्पादयति स एतमर्धमासगम् सधमादम् देवै सोमम् पिबति यन्मै ्यामिक्षयामाभास्यायाञ्जयतेयैवासो देवानाम् वशानो बन्ध्यासो एवैषैतस्य साक्षाद्वादेशदेवानभ्यारोहति यथा खलु वे श्रेयानभ्यारोढः कामयते तथा करोति यद्यभविध्यति पापीयान् भवति यदि न भविध्यति सङ्ख्यावृत्कामयेतेन यज्ञेन यजेदक्षुरपवित्येन यज्ञस्ताजः पुण्यो वा भवति प्रभामीयते तस्यैतद्वतन्नानृतम् वधेन्नमाकम् समष्टीयान्नस्ति यमुपेयान्नास्य पन्कोलनेन वासः पन्कोलये युरेतद्धि देवाः सर्वम् न कुर्वन्ति एष वै देवरथो यत्
यद्दर्शपोर्णमासो योदर्शपोर्णमासा विश्वासो मे नगजतेरसस्पष्टगेवावसानेवरदेवानामवस्यतेतानि वा अङ्गापरो गुण्ठितम् वत्सरस्येद्दर्शपोर्णमासो यगेवम् विद्वान् दर्शपोर्णमासो यजतेऽङ्गापरो गष्ट्येव संवत्सरस्य प्रतिदधात्येते वेधम् वत्सरस्य चक्षुषे यद्दर्शपोर्णमासो यगेवम् दर्शपोर्णमासो यजतेताभ्यामेव सुभर्गम् लोकमनपश्यत्तेषा वै देवानाम् विक्रान्तलि यद्दर्शपोर्णमासो यगेवम् वृत्तान् दर्शपोर्णमासो यजते देवानामेव विक्रान्तिमहविक्रमदयेधमेते भयानः पन्था यद्दर्शपोर्णमासो यगेवम् विद्वान् दर्शपोर्णमासो यजते यगेव ते भयानः पन्थास्तकम् समारोहत्येतौ वै देवानागम् हरि यद्दर्शपोर्णमासो यगेवम् विद्वान् दर्शपोर्णमासो यजते यामेव देवानागम् हरिताभ्यामेवैभ्योहव्यम् वहत्ते तद्वै देवानामास्यै यद्दर्शपोर्णमासो यगेवम् विद्वान् दर्शपोर्णमासो यजते साक्षादेव देवानामास्तेजुहोत्येष वेहमिर्धानि यो दर्शपोर्णमासगाजी सायम् प्रातरग्निहोत्रञ्जुहो दिगजते दर्शपोर्णमासाहरहरहरिद्धानि नागम् सुतो यगेवम् विद्वान् दर्शपोर्णमासो यजते हविर्धान्यस्मेति सर्वमेवास्य परिहृष्ट्यम् दत्तम् भवति देवा वा हरियज्ञम् ते दर्शपोर्णमासावपुनन्तौ वा एकौ भूतौ मेऽद्यौ यद्दर्शपोर्णमासो यगेवम् विद्वान् दर्शपोर्णमासो यजते भूता वेवै नौ मेऽद्यौ यजते नामास्यायाञ्च पौर्णमास्याञ्चस्त्रियमुपेयाज्यदुपेयान्निरिन्द्रियस्य सोमस्य वैराग्यार्धमासस्य रात्रयपत्रयासन्तासाममावास्याञ्च पौर्णमासेन् क्ष्मद्राजानैयक्ष्मद्राजयक्ष्मस्य जन्मयत्पापीयानभवत्तत्पापयक्ष्मस्य यद्ध्यायाभ्यामविन्दत्तध्यायेऽन्यस्तयेव मेतेषायक्ष्माणाम् जन्म वेदनैन मेते यक्ष्माविन्दन्ति सगेते एव नमस्त्यन्नपादावत्ते अब्रूताम् परम् वृणावः देवानाम् भागधे असा भावसि देवा इद्यान्ता इति तस्मात् सदृशीनागौ रात्रेणाममावास्यायाञ्च पौर्णमास्याञ्च देवा इद्यन्तये ते हि देवानाम् भागधे भागधा अस्मे मनुष्या भवन्ति एवम् वेद भूतानि कृतमग्नम् सद्यो मनुष्या अर्धमासे देवा मासि पितरः संवत्सरे वनस्पतयस्तस्मादहरहर्मनुष्या अशनमिच्छन्ते अर्धमासे देवा युज्यन्ते मासि पितृभ्यः क्रियते संवत्सरे वनस्पतयः फलम् गृह्णन्ति एवम् वेदहन्ति क्षुधम् भ्रातृव्यम् देवावेनर्थिन यजुष्य श्रयन्तते सामन्मेवाश्रयन्त हिङ्करोति सामैवा करिहिङ्करोति यत्रैव देवाश्रयन्तैनान् प्रयुङ्क्ते हिङ्करोति पाचकेवैषयोगो हिङ्करोति प्रजा एव तद्यजमानसृजते त्यप्रथमामन्वाहत्रिणुत्तमाङ्गस्यैव यद्वर्षन्नह्यत्यप्रस्रगुंसाय सन्ततमन्वाह प्राणानामन्नाद्यस्य सन्त त्याथो रक्षसामपहत्ते रासन्तरेम् प्रथमामन्वाहरासन्तरो वा अयम् लोक इममेव लोकमभिजयदित्रिर्विगृह्णादित्रयमे लोका इमानेव लोकानभिजयति बार्हजेमुत्तमामन्वाह बार्हतो वा असौ लोकोमुमेव लोकमभिजयति प्रभो वा जायित्यनिरुक्ताम् प्राजापत्यामन्वाहयज्ञो मे प्रजापतिर्यज्ञमेव प्रजापतिमारभते प्रभो वाजायित्यन्वाहान्नम् वै वाजान्नमेवावरुन्धे प्रभो वाजायित्यन्वाह तस्मात् प्राचेन कुम्भेतोऽधीयते ज्ञायाहि वीतय इत्याह तस्मात् प्रजाजायन्ते प्र
तमो वाजायित्यन्वाहमासा वै वाजाहर्थमासा अभिद्यवो देवाः विष्णुम् दोर्गोर्घृताजियज्ञो देवाञ्जिगाजिगिरमानस्तुम् न गृतमसीतमधीत्येव यज्ञस्य प्रियम् धामावरुन्धेयम् कामयेत सर्वमायुजयाभो वाजायुजितस्यानोच्चाग्नायाभिवेतयगिरि सन्ततमुत्तरमर्धर्च मालभेद प्राणेनैवास्यापानन्दाधार सर्वमायुले त्रियो वा रत्निगुं सामिधेनीनाम् वेदारत्नामेव भ्रातृव्यम् कुरुते धर्तो सन्दधाद्वेद वा रत्निः सामिधेनीनाम् वेदारत्नामेव भ्रातृव्यम् कुरुतर्षेर्वा एता निर्मिता गच्छामिधेन्यस्तायदसंयुक्तास्य प्रजया वसुभिर्विदमानस्य विदिष्ठेरन्नर्धर्तो सन्दधा संयुनक्तेवैनास्ता अस्मै संयुक्ता अवरुद्धाः सर्वामासि सन्दुक्रे अयज्ञो वागेशयो सामाग्नायाहि वीतयमित्याहरथम् दरस्येषवर्णस्तन्त्वा समिद्भिरङ्गिरमित्याह वामदेव्यस्येषवर्णो बृहदग्ने सुवेर्यमित्याह बृहद एषवर्णोऽयदेतम् धृतमन्वाह यज्ञमेव तत्सामम् वन्तम् करोत्यज्ञमस्मिन् लोकासीदादित्योऽस्मिन्ता विमो लोकावशान्तावास्तान्ते देवाब्रुवन्ने देवो यो भामे त्यज्ञायाधिवेतयमित्यस्मिन् लोके गुणवदध बृहदग्ने सुवेर्यमित्यमस्मिन् लोकाधित्यन्ततो वादिमो लोकावशाम्यतान्यदेवमन्वाहानयो लोकयो शान्त्यैषाम्यतोऽस्मादिमो लोकौ यगेवं वेद पञ्चदश सामिधेनेरन्वाह पञ्चदश वार्धमासस्य रात्रयोऽर्धमासः संवत्सराप्यचेतासां त्रीणि शतानि षष्टिश्चाक्षराणि तावते संवत्सरस्य रात्रयोक्षरश एव संवत्सरमाधश्च परुक्षेपश्च ब्रह्मवाद्यमवदेतामस्मिल्लादावाद्यञ्जनयामयधरो नो ब्रह्मीयानि त्रिवेदोऽभ्यवधत्तधूममजनयन् परुक्षेपोऽभ्यवधत्सोऽग्निमजनयदृशैत्यब्रवीत्यक्समावद्विद्वकथात्वमग्निमजीदनो नाहमिदिशामिधेनेनामेवाहम् वर्णम् वेदेत्यभ्रवेद्यभ्रतमत्पदमनोच्यते सहाधाम् वर्णस्तन्ता समिद्भिरङ्गिरणिजाहदामिधेने श्वेव तज्ज्योतिर्जनयदिस्त्रियस्तेन यद्रस्त्रियस्तेन यद्गायत्र्यस्त्रियस्तेन यत्सामिधेन्यो षण्मतीमन्वाहतेन मुग्स्पतेस्तेन सेन्द्रास्तेन मिथुनाद्यदेवानाम् दूतासीतुशनाकाव्योऽसुरानान्तौ प्रजापतिम् पश्चमैतागुंध प्रजापतिरग्निम् दूतम् प्रणेमह यत्कभिपर्यावर्तदपतो देवाभवन् परासुरायस्तैवम् विदुषो दोदम् वृणेम हरिजन्वाह भवत्यात्मना परास्य भ्रातव्य भवत्यध्वरवतीमन्वाह भ्रातव्यमेवेतयाध्वरति सोऽष्टमेव हयित्याह पवित्रमेवेतमानमेवेतयामवेति समिद्धो अनाहुदेत्याह परिधिमेवैतम् परितथाच्च स्कन्दायतर्वोर्ध्वमभ्यादध्याद्यथा बहिः परिधिस्कन्दतिदृगेव तत्र अग्रयो हव्यवाहन देवानाम् कव्यवाहनस्य दृणागम् सह रक्षा असुराणान्तरेतर्ख्याशकम् सन्ते माम् वरिष्यते मामिति वृणेद्भगम् हव्यवाहनमित्याहय एव देवानान्तम् वृणेत आरुषेयम् वृणेते बन्धो देवनेत्यसो सन्धत्ते परस्ता सर्वाचो वृणेते तस्मात् परस्ता सर्वाञ्च मनुष्यान् पितरो न प्रविपते अग्ने महागम् असेत्याह महानिक्षेषयज्ञब्राह्मणेत्याह ब्राह्मणाच्येष भारतेत्याहैष हि देवे ब्रोहव्यम् भरति देवेद्धरित्याह देवाच्येतमैन्धनमन्विद्धरित्याह मनुर्च्येतमुत्तरो देवेभ्य ऐन्धृष्टधरित्याहैष गोच्ये
ఏతమస్తు మన్విప్రానమతి సహిత్యాహవిక్షుస్వాంసవిషస్తవయోక్యేతేక్షుస్వాం స బ్రహ్మదగుంషితహిత్యాహ బ్రహ్మదగుంషితోక్యేషాహమిత్యాహుదిర్యస్య ప్రియతమా ప్రణేర్యజ్ఞానామిత్యాహ ప్రణేర్యజ్ఞానాగం ప్రసేరద్ధరానామిత్యాహైషయిదేవదథోదోర్తోహోదేత్యాహనక్యేతం కశ్చన తరధిగోర్మ్యమాడిత్యాహ సర్వజ్ఞేణ దేవానాదేవపానమిత్యాహోర్కేణదేవపానోరాగంజివాగస్తం పరిభోరీత్యాహ దేవాణ పరిభోర్యద్రోజావహ దేవ దేవయజమానాయ బిభ్రాతృవ్యమస్మే జనయేదావహ దేవాయమానాయ ైతేనర్ధయ్యగ్నిమగ్నావహ సోమమావహేత్యాహ దేవతా పూర్వమహ్మయత ఆచార్య దేవాయవః సుయజాతయజ జాతవేదయిత్యాహాగ్నిమేవదత్సర్గస్య దిశోస్తదగంషితో దేవేభ్యోహవ్యం వహత్యగ్నిర్హోదేత్యాహాగ్నిర్వై దేవానాగం హోదాయదేవ దేవానాగం హోదాతం వృణేతే స్మా వయమిత్యాహాత్మానమేవ సత్వంగమయతి సాధుతే యజమాన దేవదేత్యాహాశిషమేవైతామాశాస్తేయద్బ్రూయాద్యోగ్నిగం హోతారమవృథాయిత్యగ్నినాభయతోభిజమానం పరిగృహ్ణీయాత్మవాయుధస్యాద్యజమాన దేవత్యా వే జుహోర్భ్రాతుర్యదేవత్యోపభర్జర్వే ఇవ బ్రూయాద్భ్రాతుర్యమస్మై జనయేభ్యదవతే మధ్వర్య సృజమాశ్చస్వేత్యాహ యజమానమేవైతేన వర్ధయతి దేవాయుమమిత్యాహ దేవాని కేషావతి విశ్వమానామిత్యాహ విశ్వజ్ఞకేకామతీనామహే దేవాగం ఈడేన్యాన్నమస్యామ నమస్యాని యజామయజ్ఞిగానిత్యాహ మనుష్యా వా ఈడేన్యాతరా నమస్యా దేవాయజ్ఞియా దేవత ఏవ తద్యథా భాగం యజతి త్రేజస్త్రిజానన బ్రూజాద్రాజన్యస్య త్రయో వా అన్యే రాజన్యాత్ పురుషా బ్రాహ్మణో వైశ్య శ్రోద్రస్థానేవా స్వా అనుకాంకరోభి పంచదశాన బ్రూజాద్రాజన్యస్య పంచదశో వై రాజన్యస్మగే వై అగ్రస్థో మే ప్రతిష్టాపయతి త్రష్టుభా పరిదధ్యాదింద్రియం వై త్రష్టుకింద్రియగా వఖలు వై రాజన్యో యజతే త్రష్టుభైవా స్మానింద్రియం పరిగృహ్ణాది యసి కామయేణ బ్రహ్మవర్చసమస్తి గాయత్రియా పరిదధ్యా బ్రహ్మవర్చసం వై గాయత్రే బ్రహ్మవర్చసమేవ భవతి సప్తదశానుబ్రోధా వైశ్యస్య సప్తదశో వై వైశ్యస్తగే వైరగ్రస్తో మే ప్రతిష్టాపయతి జగత్యా పరిదధ్యా జాగదా వై పశవః పశుకామః ఖలు వై వైశ్యో యజతే జగత్యైవాస్మై పశోన్ పరిగృహ్ణాత్యే ఏకవింశతి మన బ్రూజాత్ ప్రతిష్టాకామస్తైక వింశ స్తోమానాం ప్రతిష్ఠిత్యే చతుర్వింశతి మన బ్రూజాత్ బ్రహ్మవర్చసకామస్య చతుర్వింశత్యక్షరాగాయత్రీ గాయత్రీ బ్రహ్మవర్చసం గాయత్రియైవాస్మై బ్రహ్మవర్చసమవరుంధ త్రిగుంశతమన బ్రూజాదన్నకామస్య త్రిగుంశదక్షరాజాన్నం విరాజైవాస్మా అన్నాద్యమవరుంధె ద్వాత్రికంశతమన బ్రోజాత్మతిష్టాకామస్య ద్వాత్రికంశలక్షరానష్టనష్టందాం పదిష్టా ప్రదక్షిత్యే క్షత్రికంశతమన బ్రోజాత్ పశుకామస్య క్షత్రికంశలక్షరాహరా పశవ బృహత్యైవాస్మై పశోనవరుంధే చతుశ్చత్వారికంశతమన బ్రోజాదింద్రియకామస్య చతుశ్చత్వారికంశలక్షరా త్రిష్టకేంద్రియం త్రిష్టభైవాస్మాయింద్రియమవరుంధే ంశమన బ్రూజాత్ పశుకామస్యాష్టాచత్వారింశదక్షరా జగతీ జాగదా పశవో జగత్తైవాస్మై పశోనవరుంధే సర్వాణి ఛందాగస్య న బ్రూజాత్ బహుజాజినః సర్వాణి వా వేదస్త ఛందాగస్య వరుద్ధాని గా బహుజాజ్య పరిమితమన బ్రూజాదపరిమితస్యావరుద్ధ్యై
निवेदम् मनुष्याणाम् प्राचीनावेदम् पितृणामुपवेदम् देवानामुपव्ययते देवलक्ष्ममेव तत्पुरुते तिष्ठन्नन् वाहतिष्ठन्नन् वाहवर्गस्य लोकस्याभिजित्या आसीनो यदत्यस्मिन्नेव लोके प्रतिष्ठति यत्क्रौञ्चमन्वाः सुरम् तद्यन्मन्त्रम् मा नृषम् तद्यदन्तरा तत्सदेवमन्तरा नोच्यकम् सदेव ृतान भोवन्नपन्सानः समरुक्षन्नन्तर्वेद्यन्यः पादो भवति बहिर्वेद्यन्योऽसान् बाहाध्वनाम् विधृत्ये पथामसगुं रोहायाथो भूतम् चैव भविष्यच्चावरुन्धेऽथो परिमितम् चैवापरिमितम् चावरुन्धेऽथो ग्राम्यागश्चैव पशुरारण्यागश्चावरुन्धेऽथो देवलोकम् चैव मनुष्यलोकम् चाभिजयति देवा वैलामिधेनेरनोच्चैर्गन्धान्दवस्यान् स प्रजापयस्तोष्णेमाघारमाघारयत्तदो वै देवायज्ञमन्नवश्यनयत्तोष्णेमाघारमाघारयति यज्ञस्यानुख्यात्याथोसामिधेनेरेवाभ्यनत्यलोक्ष भवति एवम् वेदाथो तर्पयत्येवैनाश्रव्यते प्रजया वसुधर्य एवम् वेदयतेकजाघारयतेकान् प्रेणीयाद्यद्वाभ्यान्ते प्रेणीयाद्यत्यसिभिरलितत्रे जयमनसाघारयति मनसाख्याप्तमाप्यते जर्यम् च माघारयत्यधम् वक्तारम् वाच मनश्चात्पीयतामहम् देवेभ्योऽहव्यम् वहामेति वागब्रवीदहम् देवेभ्यैमनस्तव प्रजापतिम् प्रष्टमेताकम् स्वाभ्रवे प्रजापदद्भूते एव त्वम् मनसो धियद्धि मनसा ध्यायवितरद्वाचा वदति वितरत्खलु तद्भ्यन्न वाचा जुहवन्नित्य प्रभेत्तस्मान्मनसा प्रजापदये जुःपथि मनयि बहिः प्रजापतिः प्रजापते प्राप्यैवधि संवाक्य पुनात्येवैनान्तम् मध्यमन्तयो वे प्राणा प्राणानैवाभिजयधितृदक्षिणाभ्यन्तरे इमे लोकाभिमानेव लोकानभिजयधितृदुत्तराभ्यन्तयो वे देवयानाः पन्थानस्तानेवाभिजयधितृपमादेत्रयो वे देवलोकादेवलोकानेवाभिजयधिद्वादशसम्पद्यन्ते द्वादशमासाः संवत्सरः संवत्सरमेव प्रीणाक्षसोऽसंवत्सरमेवास्मापदधाति तु वर्गस्य लोकस्य समष्ट्या आधारमाघारयति तिरगि भवेषु वर्गो लोकस्सु वर्गमेवास्मे लोकम् प्ररोचयत् त्रिजुमाघारयत् त्रिजुर्बहि प्राणस्तन्दमाघारयति प्राणानामन्नाद्यस्य सन्दत्याथो रक्षधामपहत्येयम् कामयेन प्रवाजुकस्यादि जिह्मन्तस्याघारये ेवास्माद्यम्भन्नयति ताजक्रमीयते शिलो वा एतद्यज्ञस्य यदाघार आत्मा ध्रुवाघारमाघार्यध्रुवागम् समनक्यात्मन्नेव यज्ञस्य शिरः प्रतिदधाद्यज्ञदेवानाम् दूताशेद्देव्यासुराणान्तौ प्रजापतिम् प्रष्टमेताकम् स प्रजापतिर्ब्राह्मणमब्रवीदेतद्विब्रूहेत्याश्रावये जीतम् देवाश्रुणोतेति मावदरब्रवीदग्निर्देवो होते एव देवानान्तमवृणीतो देवासुरायस्यैवम् विदुषः प्रवरम् प्रवृणते भवत्यात्मना परास्य भ्रातव्यो भवति ब्राह्मणश्च ब्राह्मणश्च प्रष्टमे याताम् ब्राह्मणायाध्याहात्मनेभ्याः यद्ब्राह्मणम् पराः पानम् पराः तस्मात् ब्राह्मणो न परोच्यः आयुष्ट आयुर्दाहज्ञाप्यायस्वदन्तेव देहेडबुधोत्तमम् प्रणो देव्यानोधिमोऽग्नाविष्णो अग्नाविष्णो इमम् मे वर्णधत्वायाम् विदृत्यम् चित्राम् अपाल्लपादाख्यस्थादुपस्थम् जह्मानामूर्ध्वो विद्युदम् वसानः तस्य ज्येष्ठम् महिमानम् वहन्ति हिरण्यवर्णाः पर्यन्ति लक्ष्मेः समन्यायन्त्युपयन्त्यन्याः समानमूर्वन्नद्यः प्रणन्ति
तमोषुजुंशुजयोगेदिवागुंसमपान्न पादम् परितस्थुरापः तमस्मे राजिपदयोगिमानम् मन्मृज्यमानाः परियन्त्यापः स शुक्रेण शिक्वणा रेवदग्निर्धेजायाग्नो घृतनिर्निगप्सो इन्द्रावरुणयोरहगम् सम्राजोरभावृणे तानो मृणाच ईदृशे इन्द्रावरुणायममध्वराय नो विषेदनायमहि शर्म यच्छदम् दीर्घप्रयज्ञमगयो मनुष्यति वयम् जयेम पृतनासु दोढ्यः आनो मित्रावरुणा प्रभाहवा कर्णाग्ने वरुणस्य विद्वान् देवस्य हेणोपयासु ज्येष्ठाः यजिष्ठो वन्धितमश्रोषिदानो विश्वाद्वेषागम् शत्रुमोऽध्यस्पत् सरतन्न अग्ने ममो भवति नेजिष्ठो अस्याभुषोऽव्यष्टौ अवयक्ष्मणो वरुणजूरदानो मेघमृटेकगम् सुहवो नयेधि प्रायमग्निर्भरतस्य सिंहेव यत्सौर्यो न रोचते बृहद्भाः अभियः पूर्वम् पृतनासु तस्थौ दीदाय देव्यो अतिथिः शिवो नः प्रदेयक्षप्रदयर्मिमन्मभोरिधावन्द्यो नो हवेषु धन्वन्निव प्रपाहित्वमग्ने यक्षवे पूरवे प्रत्रायन् विवाजसा विज्योतिषा सत्त्वमग्ने प्रतीकेन प्रत्योषयातु धान्यः वृक्षयेषु दीद्यते तगुम् सुप्रतीकगम् सुदृशज्ञस्पञ्चमविद्वागुम् सोऽभिजुष्टरगुम् सपेम स यक्षद्विष्पा वयिनानि विद्वान् प्रहव्यमग्निरमृते शोचते अगुम् होमुचे विवेशयन्माविन इन्द्रेन्द्र क्षत्रमिन्द्रियाणि शतक्रतोनुते दायि ॐ समिधो यजति वसन्तमेव तो नाम वरुन्धे तनो न पादङ्गजति ग्रेष्ठमेवावरुन्धयिडो यजति वर्षादेवावरुन्धे बर्हिर्गजति शरदमेवावरुन्धे स्वाहाकारङ्गजति हेमन्तमेवावरुन्धे तस्मात् स्वाहाकृता हेमन्वशमोपसेजन्ति समिधो यजत्युषसगेव देवता नाम वरुन्धे तनो न पादङ्गजति यज्ञमेवावरुन्धयिडो यजति पशूनेवावरुन्ध ृगजति प्रजामेवावरुन्धे समानयत उपभृतस्तेजो वा आद्यम् प्रजापरिः प्रजा स्वेव तेजो दधाति स्वाहाकारङ्गजति वाचमेवावरुन्धे दशसम् पद्यन्ते दशाक्षरा विराडन्नम् विराट् विराजीवान्नाद्यमवरुन्धे समिधो यजत्यस्मिन्नेव लोके प्रतिष्ठति तनो न पादङ्गजति यज्ञ एवान्तरिक्षे प्रतिष्ठति नो पशस्वेव प्रतिष्ठति बर्हिर्गजतिगेव प्रतिष्ठति स्वाहाकारङ्गजति सुवर्गदेव लोके प्रतिष्ठति चेतावन्तो वै देव लोकास्तेष्वेव यथा पूर्णम् प्रतिष्ठति देवासुरायेषु लोकेष्व स्पर्धन्ते देवाः प्रयाजैरेभ्यो लोकेभ्यो सुरान् प्राणुदन्त तत्प्रयाजाम् प्रयाज यस्त्वैयस्त्वैवम् विदुषः प्रयाजायुज्यन्ते प्रयेभ्यो लोकेभ्यो भ्रातृव्यानुगतेऽभिक्रामम् जुहोत्यभिजित्येयो वै प्रयाजानाम् मिथुनम् वेध प्रयया पशुभिर्मिथुनैर्जायते समिधो भक्मीरिव यजति तनो न पादमेकमिव मिथुनम् भक्मीरिव यजति बर्हिरेकमिव मिथुनम् तदेतद्वै प्रयाजानाम् मिथुनैयजेवम् वेध प्रजया पशुभिर्मिथुनैर्जायते देवानाम् वा अनिष्टा देवता आसन्नसासुरा यज्ञमजिघाकम् सन्ते देवा गायत्रीम् जौहन् पञ्चाक्षराणि प्राचीनानि त्रीणि प्रतीचीनानि ततो वर्म यज्ञानभवद्वर्म यजमाना यत्र याजानो याजा यज्यन्ते वर्मैव तद्यज्ञाय क्रियते वर्म यजमानाय भ्रातृव्या विभोत्ते तस्मात् पुरस्ताद्वर्गीयः पश्चाद्धीयो देवा वै पुराक्षोभ्यगिस्वाहाकारेण प्रजातेषु यज्ञम् सज्ञस्थाप्यमपश्यन्तज्ञस्वाहाकारेण प्रजातेषु समस्थापयन्विवाजेन यज्ञम् छिन्द
सन्ति यत्स्वाहाकारेण प्रजाजेषु सर्गस्थापयन्ति प्रजाजानित्वा हवेगस्यभिधारे यज्ञस्य सन्तत्या अथो हविदेवा करसो यथा पूर्वमुपैति पिता वै प्रजाजा प्रजानो याजागत्प्रजाजानित्वा हवेगस्यभिधारयति पितेवदत्पुत्रेण साधारणम् कुरुते तस्मादाहुर्यश्चैवम् वेदयश्च न कथा पुत्रस्य केवलम् कथा साधारणम् विदुरित्यस्कन्दमेव तद्यत्प्रजानेष्टेन स्कन्दति गायत्रेव तेन गर्भम् धत्ते सा प्रजाम् पशो यजमानाय प्रजनयति चक्षुषेवानेते यज्ञश्रयदाज्यभागौ यदाज्यभागौ यजति चक्षुषी एव तद्यज्ञस्य प्रतिदधाति पूर्वाध्येजुहोति तस्मात् पूर्वाध्ये चक्षुषे प्रबाहुजुहोति तस्मात् प्रबाहुश्चक्षुषे देव लोकम् वा यजमानो न पश्यति प्रतिलोकम् सोमेनोत्तराध्ये ग्रयेजुहोति दक्षिणाध्ये सोमायैवमिमौ लोकामणयोर्लोकयोर्लुख्यात्ते राजानौ वा नेतौ देवतानाम् यदग्ने सोमावन्तरा देवता युज्येते देवतानाम् विधत्ते तस्माद्राज्ञामनुष्ठा विधृता ब्रह्मवादिना वदन्ति किम् तद्यज्ञे यजमानः कुरुते येनान्यतो ददश्च पशोन् राधानो भयतो ददश्चेत्कृतमनोच्चाद्यभागस्य जुषाणेन यजति तेन ण्यतो ततो दाधारच्च मनोच्च हविषरिता विजनितेन भयतो ततो दाधारमूर्धन्वते पुराणवाक्या भवति मूर्धानमेवैनकम् समानानाम् करोति नियत्वत्या यजतिभ्रातुर्व्यस्तेव पशान् नियुवते केशिनकम् हसाभ्यम् केशीधाव्यगामिरुवाच सप्तपथान्ते शक्पदे विश्व यज्ञे प्रयोक्ता देयस्ते वीर्येण प्रजातान् ृदधे प्रतिजनिष्यमानायस्ते वीर्येणोभयोर्लोकयोर्ज्योतिर्धत्ते यस्ते वीर्येण पूर्वाध्येनानड्वान्भुनक्तिदघनार्थेन धेनुरिति पुरस्ताल्लक्ष्मादोन्वाक्या भवति जातानेव भ्रातृव्यान्भृदल उपरिष्टाल्लक्ष्मायाज्यादिनिष्यमानानेव प्रतिनृदते पुरस्ताल्लक्ष्मापुरोन्वाक्या भवत्यस्मिन्नेव लोके ज्योतिर्धत्त उपरिष्टाल्लक्ष्मायाज्यामुष्मिन्नेव लोके ज्योतिर्धत्ते ज्योतिष्मन्तावस्मायिमो लोको भवतो गिरेवम् वेद पुरस्ताल्लक्ष्मापुरोन्वाक्या भवति तस्मात् पूर्वाध्येनानड्वान्भुनक्युपरिष्टाल्लक्ष्मायाज्यातस्माज्जघनाध्येन धेनुर्यगेवम् वेद भुङ्क्तयेन मेत वज्राज्यम् वज्राज्यभागो वज्रो वषट्कारस्त्रिपदमेव वज्रम् संभृत्य भ्रातुव्याय प्रहरत्य सम्पत्कारमभवोर्यवषट्करोत्ये गायत्रे पुरोर्वाक्या भवति त्रष्टव्याज्या ब्रह्मन्नेव क्षत्रमन्वारम्भयति तस्माद्ब्राह्मणो मुख्यो मुख्यो भवति एवम् वेद प्रैवैनम् पुरोर्वाक्ययाः प्रणयति याद्यया गमयति वषट्कारेणैवैनम् पुरोर्वाक्यया दत्ते प्रयच्छति याद्यया प्रतिवषट्कारेण स्थापयति त्रिपदा पुरोर्वाक्या भवति त्रयिमे लोका येष्वेव लोकेश प्रतिष्ठति चतुष्पदा याद्या चतुष्पदमेव पशूनवरुन्धेऽध्यक्षतो वषट्कारो दिवाजनमानः पशुष्वेवोपरिष्टात् प्रतिष्ठति गायत्रे पुरोर्वाक्या भवति त्रिष्टव्याद्यैषा वै सप्तपदा शक्वरे यद्वानेतया नेवाशिक्षन्तरशक्वमनिज एवम् वेद शक्नात्येव यच्छिक्षते प्रजापतिर्देवेभ्यो यज्ञान् व्याधिषत्सहात्मन्नाद्यपधत्ततम् देवाब्रुवन्नेषवाम यज्ञायराज्यमप्येव नोत्रास्पिति स्वाब्रवेत्यजानुभाज्यभागावस्त्रणानभिहारयानेतस्मात्भागावस्त्रणन्तभिहारयन्ति ब्रह्मवादिना वदन्ति कस्मात् सत्याज्ञातयामान्यज्ञानि हवेगस्य जातया ममाद्यमिति प्राजा भक्त्यमिति ब्रोजातयातया माभिदेवानाम् प्रजापतिरिति छन्दागुंसि देवे
चतुरभत्तमधारयन् पुरोनुभाग्यायैयाज्यायै देवतायै वषट्काराय चतुरभत्तम् जुहोदिछन्दायस्येव प्रीणादिदान्यस्य प्रेतानुदेवेभ्यो हव्यम् वहन्त्यम् गिरसो वा विदमुत्तमास्तु भर्गम् लोकमायम् तदृशो यज्ञमास्तभ्यमागन्ते पश्यन् पुरोटाशम् कोर्मम् भोतकम् सर्पम् दन्तमब्रुवन्निन्द्राय धियस्व बृहस्पतये धियस्व विश्वेभ्यो देवेभ्यो धियस्वे रिसनाद्धियतमब्रुवन्नग्नये धियस्वे रिसोऽग्नये ष्टाकपालो मा भास्यायाम् च पौर्णभास्याम् चुतो भवति स्वर्गस्य लोकस्याभिजित्ते तमब्रुवङ्गो भोवमित्यप्रवेत्यथाक्षोपाक्तो वार्च्छत्येवमपालमित्युपरिष्टाधभ्यज्ञाधस्तादुपालज्ञ स्वर्गस्य लोकस्य समष्टे सर्वाणि कपालान्यभिप्रथयति तावतः पुरोटाशानमुष्मिल्लोके भिजयति यो विदग्धस्तनैरुतो यो श्रुतस्वनौद्गो यः श्रुतस्वस्वदेवस्मादपि भक्ताय भक्मनाभिवादेति तस्मान्मागुंसेनाक्षिछन्नम् वेदेनाभिवादेति तस्मात्केशे श्रिरच्छन्नम् प्रच्युतम् वारेतरस्माल्लोकाधगतम् देव लोकै यच्छ्रुतकम् हविरणभिखारितमभिखारयोद्वासयति देवत्रै वैरद्गमयति यद्येकम् कपालम् नश्येते गोपादः संवत्सरस्यानवेदस्यादशयजमानः प्रमीये जगद्वेदश्चेताम् द्वौ मासौ संवत्सरस्यानवेदौ स्यातामशयजमानः प्रमीयेत सङ्ख्यायोद्वासयति यजमानस्य गोपीथायदिनश्चेदाश्विनौकपालन्यत्ववेद्या वा पृथिव्यमेककपालमश्विनौ मे देवानाम् भिणदोताभ्यामेवास्मै भेषजम् करोदिद्या वा पृथिव्यगेककपालो भवत्यनयोर्वा एतन्नश्यति यन्नश्यत्यनयोरेवेनद्विन्दजप्रतिष्ठित्यै देवस्त्यप्तासमितः प्रथमयति स्फमादत्ते प्रसोत्याश्विनाद्बाहुभ्यामित्याहाश्विनौ हि देवानामध्वर्यूपास्ताम् वोष्णाहस्ताभ्यामित्याहयत्ते शतभृष्टिरसिवानस्मत्यात्तिषतो मधयित्याह वज्रमेव सत्सर्गश्च निर्भ्रातृव्याय प्रहरिष्यान् सम्भयजनुहरत्येतावदेवै पृथिवीयावदेवेस्तस्यागेता भ्रातर्जन्निर्भजति तस्मान्नाभागम् निर्भजम् नित्रुहरनित्रैरिमे लोकाभ्यगेवैरल्लोकेभ्यो निर्भजति तोष्ण्येन् चतुर्थकम् हरत्यपरिमिता देवैरन्निर्भजत्युद्धन्द्रियदेवास्याहमेऽध्यन्तरमहन्त्युद्धन्द्यतस्मादोषधयः परा भवन्ति मूलम् छिनत्य भ्रातर्व्यस्त्वेव मूलम् छिनत्य पितृदेवत्यादिखाते यदि खनति प्रजापतिना यज्ञमुखे प्रतिष्ठायै खनति यजमानमेव प्रतिष्ठाङ्गमयति दक्षिणतो बर्हीयसे करोति देवयजनस्यैव रूपमः पुरेशपते करोति प्रजावे पदभः पुरेशम् प्रदयेवैनम् पदभः पुरेशवन्दम् करोत्युत्तरम् परिग्राहम् परिगृह्णात्येतावदेवे पृथिवी यावदेवे यस्तस्यागेतावत एव भ्रातृव्यम् निर्भज्यात्मन उत्तरम् परिग्राहम् परिगृह्णा एतत्करोति यद्वेदिम् करोति धा अधिस्वधा अधीति योजप्यतेषाम् ते प्रोक्षयेनासादयत्या भोविरक्षोऽग्निरक्षसामपहत्यैष्टस्य आत्मन् साधयति यज्ञस्य सन्दत्यैयम् दृष्ट्या सन्ध्याये क्षुतेनैनमर्पयति ब्रह्मवादिना वदन्त्यद्भ्यदहवेगम् शिप्रोक्षेक्येनापयति ब्रह्मणे दिब्रूयादद्भिर्केव हवेगम् शिप्रोक्षति ब्रह्मणापयिध्मा परिः प्रोक्षति मेऽध्यमेवैनत्करोति वेदिम् प्रोक्षतृक्षा वागेषा लोमकामेऽध्या यद्वेदर्मेऽध्यामेवैनाम् करोति दिवे त्वान्तरिक्षाय त्वा पृथिव्यैत्येति बर्हिरासा
आद्य प्रोक्षत्वेभ्यगेवैनल्लोकेभ्यः प्रोक्षति क्रूरमिव मागे तत्करोति यत्खनत्यपो निनयति शान्ति पुरस्तात् प्रस्तरम् गृह्णाति मुख्यमेवैनम् करोतीयन्तम् गृह्णाति प्रजापतिना यज्ञमुखेन संवितम् बलिः स्तृणाति प्रजावे बलिः पृथिवी वेदिः प्रजागेव पृथिव्याम् प्रतिष्ठापयत्यनति दृष्टग्यस्तृणादि प्रजयैवैनम् पशुभिरनति दृष्टम् करोत्युत्तरम् बलिगिषः प्रस्तरगृह्णादयति प्रजा वै बलिर्यजमानः प्रस्तरो यजमानमेवायजमानादुत्तरम् करोति तस्माद्यजमानो यजमानादुत्तरोऽन्तर्दधा दिव्यावृत्या अनग्निहविष्कृतमेवैनकम् सुवर्गम् लोकम् गमयति त्रेधानक्तित्रय इमे लोकागेभ्यगेवैनम् लोकेभ्यो नक्तिन प्रतिशृणादि यत्प्रतिशृणीयादनोद्ब्रह्मापुकम् यजमानस्य स्यादुपरि वक्रहरत्युपरि वयसुवर्गो लोको नियच्छति वृष्टिमेवास्मै नियच्छति नात्यग्रम् प्रहरेद्यनत्यग्रम् प्रहरेदत्यासारिण्यः भर्योर्नाशुकास्यान्न पुरस्तात् प्रत्यस्येभ्यः पुरस्तात् प्रत्यस्येत् सुवर्गाल्लोकाद्यजमानम् प्रतिनुते प्राञ्चम् प्रहरति यजमानमेव सुवर्गम् लोकम् गमयति न विष्पञ्चम् वियुजाद्यद्विष्पञ्चम् ऊर्ध्वमुद्योत्योर्ध्वमिव हि पुंसः पुमानेवास्य जायते यच्छेन लोपदेशेन वायो युप्येतस्कृतिरेवास्य साहस्येन यो युप्यते यजमानस्य गोपीठाय ब्रह्मवादिना वदन्ति किं यज्ञस्य यजमान इति प्रस्तरयति तस्यक्वसुवर्गो लोक इत्याहवनीय इति ब्रूयाद्यत्प्रस्तरमाहवनीये प्रहरति यजमानमेव सुवर्गम् लोकम् गमयति विवाहेतद्यजमानो लिशते यत्प्रस्तरम् यो युप्यन्ते बर्हिरणु प्रहरति शान्त्या अनारम्भण इव वागेतर्ह्यद्भर्यस्सयेश्वरो वेपनो भवितो ध्रुवासीदीमामभिमृशदीयम् वै ध्रुवास्यामेव प्रतिष्ठति न वेपनो भवत्यगा नग्नेदित्याह यद्ब्रूयादगन्नग्निरित्यग्नाभग्निम् गमयेन्निर्यजमानकम् सुवर्गाल्लोकाद्भजेदगन्नित्येव ब्रूयाद्यजमानमेव सुवर्गम् लोकम् गमयति अग्नेस्त्रयोज्यायागम् सोऽभ्यातर आसन्ते देवेभ्यो हव्यम् वहन्तः प्रामीयन्तसोऽग्निरभिभेदित्थम् वावस्यार्थिमारिष्यतीति सलिलायतसोपः प्राविशत्तम् देवताः प्रेषमेच्छन्तम् मत्स्यः प्राब्रवीत्तमशपद्धिगाधिया त्वावध्या सुर्यो मा प्रावोचयति तस्मान्मत्स्यन्धिगाधिया घ्नन्ति शप्तो हितमन्व ्रुवण्णुपनावर्तस्व हव्यन्नाम् वृणेय देव गृहीतस्याहुतस्य बहिः परिधिस्कन्धात् तन्मे भ्रातृणाम् भागधेयमसृजति तस्माद्यगृहीतस्याहुतस्य बहिः परिधिस्कन्दलितेन तद्भागधेयन्तानेव तेन प्रीणादिपरिधीन् परिदधाति रक्षसामपहत्ते सद्यस्परिशयति रक्षसामनन्मवचाराय पुरस्तात् परिदधात्यादित्योच्चैवोद्यम् पुरस्ताद्रक्षादिस्य वहन्त्योर्ध्वे समिधावा दधात्युपरिष्टादेव रक्षादिस्य वहन्ति यजुषान्याम् मिथुनत्वा यद्वे आदधाति दिवाद्यजमानः प्रतिष्ठित्ये ब्रह्मवादिनो वदन्ति सत्त्वै यजे तयो यज्ञस्यार्थ्यावसीयान्स्यादिति भूपदये स्वाहा भुवनपदये स्वाहा भूतानाम् पदये स्वाहेति स्कन्दमनुमन्त्रयेत यज्ञस्यैव ददार्चायजमानोऽवसीयान् भवति भूयसे देवता
प्रेणादि जामि वा एतद्यज्ञस्य क्रियते यदन्वञ्चौ पुरोणाशा उपागुंसि याजमन्तरादि दत्तामि त्वा याथो मिशनत्वा याग्रमुष्मन् लोकादेयद्यमास्मिन् ते देवा अब्रुवन्ने ते मौ विपर्योहामे त्यन्नाद्येन देवा अग्निमुपामन्त्रयन्त राज्येन पितरो यमन्तस्मादग्निर्देवानामन्नादो यमः पितृणागम् राजाय एवम् वेद प्रराज्यमन्नाद्यमाप्नोति तस्मादेतद्भागधेयम् प्रायच्छन् यदग्नये स्पृष्टकृते वद्यन्ति यदग्नये स्पृष्टकृते वद्यति भागधेयेनैव तद्रुद्रजम् समर्थयति सकृच्छकृतवद्यति सकृति रुद्रमुत्तरार्धादवद्यत्येषा वे रुद्रस्य जिक्ष्वायामेव दिशि रुद्रम् निरवदयते दुरभिघारयति चतुरभद्रस्याप्त्यै पशवो वे पूर्वा आहुदय एष रुद्रायपूर्वा आहुतेरभिजुभुजाद्रुद्राय पशोनपि दध्यादपशुर्यजमानस्याद जिहाय पूर्वा आहुतेर्जुहोति पशूनाम् गोपीठाय मनः पृथिव्या यज्ञियमेच्छत्सघृतम् निषिक्तमविन्दत्सोऽब्रवीत् कोऽस्येश्वरो यज्ञे विकर्तोरिताव्रूताम् मित्रावर्णौ गोरेवावमीश्वरौ कर्ता स्वयदितौ ततो गागुम् समेलयतापुम् सा यत्र यत्रन्यक्रामत्ततो घृतमपेद्य तस्माद्भृतमद्युच्यते तदस्यै जन्मोपहूतगम् रसन्तरगम् सह पृथिव्ये हेयम् वैरथन्तरमिमामेव सहान्नाद्येनोपह्वयदौपहूतम् वामदेव्यम् सहान्तरिक्षेणेत्याह पशवो मे वामदेव्यम् पशूनेव सहान्तरिक्षेणोपह्वयदौपहूतम् बृहत्सह दिवेत्याहैरम् वै बृहदिरामेव सह दिवोपह्वयदौपहूताः सप्तहोत्रादित्याहोत्रागेवोपह्वयदौपहूता धेनुः सह ऋषभेत्या मिथुनमेवोपक्वयदुपभूतो भक्षस्तखेत्याः स्वामपी समेवोपक्वयदुपभूता इत्याहात्मानमेवोपक्वयत आत्मा ह्युपहूतानाम् वसिष्ठयिडामुपक्वयते पशवो वा यडा पशूनेवोपक्वयते चतुरुपक्वयते चतुष्पादो हि पशवो मानवीत्याहमनुर्ह्येतामग्रे पश्यद्भृतपदीत्याह यदेवास्यै पदाद्भृतमपीड्य तस्मादेव माहमैत्रावरुणीत्याह मित्रावरुणौह्येनागम् समेरयताम् ब्रह्मदेव कृतमुपहूतमित्याह ब्रह्मैवोपह्वयते दैव्या अध्वर्यवुपहूता उपहूता मनुष्या इत्याह देव मनुष्यानेवोपह्वयते यैमै यज्ञमभानि यज्ञपतिम् बद्धा नित्याह यज्ञाय चैव यजमानाय चाहुषमाशास्तवुपहूतेद्या वा पृथिवी इत्याह द्या वा पृथिवी एवोपह्वयते पूर्वजे ऋतावरी इत्याह पूर्वजेत्येते ऋतावरी देवी देवपुत्रे इत्याह देवीत्येते देवपुत्रे उपहूतो यम् यजमान इत्याह यजमानमेवोपह्वयत उत्तरस्याम् देव यज्ञायामुपहूतो भूयसह विष्करण उपहूतो दिव्ये धामन्नुपहूत इत्याह प्रजा वामुत्तरा देव यज्ञा पशवो भूयोह विष्करणकम् सुवर्गो लोको दिव्यम् धामेदमसीदमसे देव यज्ञस्य प्रियम् धामोपह्वयते विश्वमस्य प्रियमुपहूतमित्याहाचम् बक्कारमेवोपह्वयते पशवो वायिडा स्वयमादत्ते काममेवात्मना पशूनामादत्ते लक्ष्यन्नः कामम् पशूनाम् प्रयच्छति वाचस्पदये त्वाहुतम् प्राश्नामीत्याह वाचमेव भागधेयेन प्रेणादि सदसस्पदये त्वाहुतम् प्राश्नामीत्याह स्वगाकृते चतुरभक्तम् भवति हविर्वे चतुरभक्तम् पशवश्चतुरभक्तम् यद्धोताः प्राश्नी
ीयाद्धोतार्तिमार्च्छेत्यदग्नो जुहुयाद्रुद्राय पशोनपि दध्यादपशुर्यजमानस्याद्वाचस्पदये त्वाहुतम् प्राश्नामीत्याह परोक्षमेवेन जुहोरिसदसस्पदये त्वाहुतम् प्राश्नामीत्याह स्वगागृत्ये प्राश्नन्ति तीर्थगेव प्राश्नन्ति दक्षिणाम् ददाति तीर्थगेव दक्षिणाम् ददाति विवारेतद्यज्ञम् छिन्दन्ति यन्मध्यदः प्राश्यन्त्यध्यर्मार्जयन्तापो वै सर्वा देवता देवताभिरेव यज्ञकम् सन्तम् वन्ति देवा वि यज्ञाद्रुद्रमन्तरायन् स यज्ञमविध्यत्तम् देवा अभिरमगच्छन्त कल्पतान् न इदमिति ते ब्रुवन् सृष्टम् वै न इदम् भविष्यति यदिमगम् राधयिष्याम इति तत्सृष्टकृतस्तष्टकृतन्तस्याविद्धन्निरकन्तनियमेन संविदम् तस्माद्यवमात्रमवद्येद्यज्जायो वद्येद्रोपयेत्तद्यज्ञस्य यदुपजस्तृणीयादभिजघारयेदुभयदः सज्ञस्वायुपव्यापदाजाभिघारयदिद्युःसम्पद्यते दिवाद्यजमानः प्रतिष्ठित्ये यत्तिरष्टीनमधिहरेतनभिविद्धै यज्ञस्याभिविद्ध्येनग्रेण परिहरति तीर्थेनैव परिहरति तत्पोष्णे पर्यहरन्तत्पोषा प्राश्य ततोरुणत्तस्मात् पूषा प्रविष्टभागो दन्तगोहितम् देवा ब्रुवन्विव अयमार्ध्यप्राशित्रियो वा अयमभूतिरितद्बृहस्पतये पर्यहरन् स्वामिभे बृहस्पतिरित्थम् वावस्यात्रिमारिष्यतीति सकेतम् मन्त्रमपश्यत्सौर्यस्य त्वा चक्षुषा प्रतिपश्यामीत्यब्रवेन्न हि सौर्यस्य चक्षुर्किञ्चन हि नस्ति स्वामिभे प्रतिगृह्णन्तम् माहिकम् शिष्यतीति देवस्य त्वासमिदः प्रसवेष्मिनाद्बाहुभ्याम् पोष्णाहस्ताभ्याम् प्रतिगृह्णामीत्यब्रवेत्सवितप्रसूतये वै न ब्रह्मणा देवताभिः प्रत्यगृह्णा स्वबिभेत् प्राश्यन्तम् माहिकम् शिष्यते यज्ञे स्वास्येन प्राश्यामीत्यब्रवीन्न ह्यग्नेनास्त्यम् किञ्चन हि नस्ति स्वबिभेत् प्राशितम् माहिकम् शिष्यते ब्राह्मणस्योदरेणेत्यब्रवीन्न हि ब्राह्मणस्योदरम् किञ्चन हि नस्ति बृहस्पते ब्रह्मणे दिस हि ब्रह्मिष्ठोपवागे तस्मात् प्राणाः क्रामन्ति यः प्राशित्रम् प्राश्नात्यभ्यर्माद्विगिता प्राणान् संवृशते मृतम् वै प्राणामृतमापः प्राणानेव यथा स्थानमुपह्वयते अग्निधादधात्यग्निमुखानेव तोन्वेणादि समिधमादधात्युत्तरा सामाहुदीना प्रतिष्ठित्या असो समिद्वत्येव जुहोदिपरिधीन् सम्माष्टिपुनात्येवैनाम् सकृत्सकृत्सम्माष्टिपराणि भक्त्ये तर्हि यज्ञश्चतुःसम्पद्यते चतुष्पादः पशवः पशोनेवावरुन्धे ब्रह्मन् प्रस्थास्यामयुत्याः प्रवागे तर्हि यज्ञ यज्ञश्रुतो यत्र ब्रह्मा यत्रैव यज्ञश्रुतस्तदेवैनमारभतेर्धस्तेन प्रमीवे द्वे मनस्याध्यक्षेष्णाशीर्षक्तिमान् स्याद्यत्तोष्णे वा सीतासं वृत्तो यज्ञस्यात् प्रतिष्ठेत्येव ब्रूयाद्वाजिवे यज्ञश्रुतो यत्रैव यज्ञश्रुतस्तदेवैनकम् सम्प्रगच्छति देव सवितरे दत्ते प्राहेत्याह प्रसो बृहस्पतिर्ब्रह्मेत्याह स हि ब्रह्मष्ठः स यज्ञम् पाहि स यज्ञवदम् पाहि समाम् पाहेत्याह यज्ञाय यजमानायात्मनेदेभ्यगेवाशिषमाशास्तेनात्याश्राव्याह देवान् यजेत ब्रह्मवादिना वदन्तेष्टा देवता अथ कथमगेते देवा यदिशन्धाकम् सीति ब्रूयाद्गायत्रेन्द्रिष्टुभञ्जगदेवित्यथो खल्वाहु ब्राह्मणावेक्षन्दांसेदितानेव दद्यति देवानाम् वारिष्टा देवता आसन्नथाग्रह्णो दज्ज्वलत्तम् देवा आहुदेभिरणो याजेष्वन्वविन्दनयदनो याजानयजत्यग्निमेव तत्समिन्धयेत दुर्वै नामासुरादे
यज्ञस्याशिषमवृन्दयद्ब्रूजाचेतदुद्यावापृथिवी भद्रम भोजित्येन तु मे वासुनैर्यज्ञस्याशिषङ्गमयेदन्द्यावापृथिवी भद्रम भोजित्येव ब्रूजाद्विजमानमेव यज्ञस्याशिषङ्गमयत्याद्भुतोक्तवाचमुदनमो वाचमित्याहेतमराक्ष्मेति वावेतदाहोपश्रुतो दिवः पृथिव्योरित्याहद्यावापृथिव्योरिः यज्ञमुपश्रुतवो मन्वतीतेऽस्मिन् यज्ञे यजमानद्यावा पृथिवीस्तामित्याहाशिषमेवैतामाशास्ते यद्ब्रूयात् सोपावसानाचस्पध्यवसाना चेति प्रमायुको यजमानस्य यदा हि प्रमीयते क्षेमामुपावस्यति सोपचरणाचस्पथिचरणा चेव ब्रूयाद्वरीयसे मेवास्मै गव्योगिमाशास्तेन प्रमायुको भवति तयो नाविद्यज्ञरिदगं हविरजुषते त्याहया अयाक्ष्मदेवतास्तारेरधामे दिवा वै तदा हयन्न निर्दिशे प्रतिवेशं यज्ञस्यासेद्गच्छे दासास्ते यजमानो साविद्याह निर्दिश्यैवैनकं सुवर्गं लोकं गमयत्यायुराशास्ते सुप्रधास्त्वमाशास्ते इत्याहाशिषमेवैतामाशास्ते सजातवनस्त्यामाशास्थगित्याः प्राणावेश जाताः प्राणानेव नान्तरे दिवसज्ञर्देवो देवेभ्यो वनते वयमग्नेर्मानुषायित्याहाद्यद्देवेभ्यो वनुते वयम् मनुष्येभ्य दिवा वै तदा हेह गधर्वामस्तेदम् च नमो देवेभ्ययित्याहयाश्चैव देवता गिधियाश्चनताभ्यगेवो भयेभ्यो नमस्ते त्मनो नार्थ्यै देवा वै यज्ञस्य स्वजा कर्तारन्नाविन्दन्ते संयम् बारहस्पत्यमब्रुवन्निमन्नो यज्ञज्ञ स्वगा कुर्विति सोऽब्रवीद्वरम् वृणेय देवा ब्राह्मणोक्तो श्रद्दधानो यजाते सा मे यज्ञस्याशीरसदितस्माद्ब्राह्मणोक्तो श्रद्दधानो यजते संयमेव तस्य बारहस्पत्यम् यज्ञस्याधेर्गच्छत्ते ब्रवीत् किं मे प्रजाया इति योपगुराते शतेन यातयाद्यो निहनत्सहस्रेण यातयाद्यो लोहितम् करभद्यावतः प्रस्कद्य पागुंसोन् सङ्गृह्णात् तावतः संवत्सरान् पितृलोकन्न प्रजानादिति तस्मात् ब्राह्मणा जनापगुरे जननिहन्या लोहितम् कुर्यादेतावता हैन सा भवति तच्छञ्यो रावृणेमहरित्य यज्ञमेव तत्स्वगा करोति तच्छञ्यो रावृणेमहित्याह संयमेव बारहस्पत्यम् भागधेयेन समर्थयति गातुम् यज्ञाय गातुम् यज्ञवदयित्याहासिषमेवैतामाशास्ते सोमङ्गजतिरेतगेव तत्प्रधानित्वष्टारङ्गजतिरेतगेव हितम् दष्टारूपाणि विकरोति देवानाम् पत्नेयजमिथुनत्वायाग्निम् गृहपदिम् यजति प्रतिष्ठित्य तेजामि वा एतद्यज्ञस्य क्रियते यदाज्येन प्रयाजा युज्यन्त आज्येन पत्ने संयाजाच मनोच पत्ने संयाजानामृताय दत्यजामित्ताया सोमिशनत्वाय पङ्क्तिप्रायणो वै यज्ञः पङ्क्तिलयन पञ्चप्रयाजा युज्यन्ते चत्वारः पत्ने संयाजाः समिष्टयजः पञ्चमम् पङ्क्तिमेवानप्रयन्ति पङ्क्तिमनोर्जन्ति युक्ष्वागिदेवहूतमागुम् अश्वागुम् अग्नेरथीरिव निहोता पूर्व्यस्वदः उतनो देवदेवागुम् अच्छागोचो विदुष्टरः स्वर्गश्वावार्याकृधि त्वगुम् हयद्यविष्ठसहतः सूनबाहुता ऋता वा यज्ञयो भुवः अयमग्निस्सहस्रिणो वाजस्य सति नस्पतिः मूर्धा गवीरगीणाम् तन्नेमिभवो यथा नमः स्वसहोदिभिः नेदीयो यज्ञमङ्गिरः तस्मै नो नमभिद्यवे वाचाभिरूपनित्यया कृष्णे चोदस्वतुष्टुतिम् कमुष्मिदस्य सेनयाग्नेरपाकचक्षसः पलिङ्गोषुस्तरामहे मानो देवानाम् विषः प्रश्नातीरिभोस्राः कृषन्नः सुलघ्नियाः
मानसमस्तदोढ्यः परिद्वेषसो अगंहतिः ओर्मिर्ननाभमावधीत् नमस्ते अग्नवोजसे गृह्णन्ति देवकृष्टयः अमीरमित्रमर्दया कुमिच्छुनो गविष्टयेऽग्ने संवेशिशोरयम् उरुकृदुरुणस्कृति बाला अस्मिन्महाधने पराभृद्भारभृद्यथा संवर्गगुंसगुं रगिञ्जया अन्यमस्मद्भिया इयमग्ने शक्तुदुक्षुणाः वर्धानो अमवच्छवः यस्याजुषन्नमस्मिनश्च मे मधुर्मखस्य वा तङ्घेरग्निर्वृधावति परस्याधिसंवतो वरागुम् अभ्यातरा यत्राहमस्मितागुम् अव विद्माहिते पुरा वयमग्ने पितुर्यथावसः अधादे सुम्नमीमहे य उग्रैवसर्यः दिग्मशृङ्गो नवगुंसकः अग्ने पुरोरुरोदिथ सखायः सम्वः संयम् च विषग्रस्तोमम् चाग्नये वरिषिष्ठाय क्षुतीनामोर्जो न त्रेधहस्पदे सर्वम् समिद्युपदे विषन्नग्ने विश्वान्निर्यः गृहस्पदे समिध्यसे समापसून्याफल प्रजापते सवेद सोमाभूषणे मौ देवौ उषन्तस्त्वाहवामः उषन्तः सवि धीमहि उषन्नुषत आवह पितरेण हविषे अर्तवे तगुंसाभप्रतिगितो मनीषात्तगुंरजिष्ठमनुनेषिपन्थाः तव प्रणीते पितरो निन्दो देवेषत्रमभजन्त धीयाः त्वया हिनः पितरः सोमपोर्वे कर्माणि चक्रप्रवमानधीयाः वन्वन्नपादः परिधिगौरपोर्णवीरेभिरश्वैर्मघवा भवानः त्वगुंसाम पितृभिः संविधानो नद्या वा पृथिवी आतदन्थ तस्मै त इन्द्रो हविषा विधेम वयज्ञस्यामपदयोरयीणाम् अग्निष्वात्तास्पितरयेह गच्छत सदः सदः सदत सुप्रणीतयः अत्ताहमेकम् शिप्रयतानि बर्हिष्यथारेकम् सर्ववीरम् दधातन बर्हिषतः पितरभूत्यर्वागिमावो हव्याचकर्माजुषध्वम् तागतापसाशन्तमेनाथास्मभ्यगम् संयोररपो दधात आहम् पितरेन् सुविदत्रागम् अविच्छिनपातम् च विक्रमणम् च विष्णाः बर्हिषतो ये स्वधया सुतस्य भजन्तमित्वस्त इहागमिष्ठाः उपभूताः पितरः सौम्यासो बर्हिष्येषु निजषु प्रियेषु प्रागमन्तत इह श्रुभन्तधि ब्रुवन्तु ते अवन्तस्मान् उदीरतामवर उत्पराश उन्मध्यमाः पितरः सौम्यासः असंयगीयोऽधिकारतज्ञास्ते नो वन्तु पितरो हवेषु इदम् पितृभ्यो नमो अस्तद्यगे पूर्वासो य उपदासयीयुः ये पार्थिवेरजस्यानिषत्ता ये वा नूनगम् सुवृजनासु भिक्षु अथा यथा नः पितरः परासः प्रत्नासो अग्रतमाशुषाणाः सुचेतयन्तीधिमुक्थशा सहक्षामाभिन्दन्तो अरुणेरपव्रन् यदग्ने गव्यवाहन पितरेण विक्षिरता वृथः व्रजहव्यानि वक्षसि देवेभ्यश्च पितृभ्यः त्वमग्नेदितो जातवेदो वाग्भव्यानि सुलभेणि कृत्वा राधा पितृभ्यः स्वधजाते अक्षन्नद्भित्वम् देवप्रयता हवीगुंषि मातरे कव्यैर्यमो अङ्गिरोभिर्बृहस्पतिर्क्वभिर्वावृधानः यागश्च देवा वा मधुर्गे च देवान् स्वाहान्ये स्वधयान्ये वदन्ति इमय्यमप्रस्तरमाहिरीदाङ्गिरोभिः पितृभिः संविधानः आत्त्वा मन्त्राः क्रमिशस्तावहन्त्रेणाराजन हविषामादयस्व अङ्गिराभिरागहि यज्ञैर्भिर्यमभैरूपैरिहमादयस्व विवस्पन्दगम्भुवेयः पिता ते स्मिज्ञे बर्हिष्या निषद्य अङ्गिरसो न पितरो न भग्वा अथर्वा नोभृगवः सोम्यासः तेषाम् भयगुंसमतौ यज्ञया नामभिभद्रे सौ मनसे स्यामा ॐ द्वितीयकाण्डः समाप्तः ॐ
प्रजापतिरकामयतः प्रजासृजेयेति सतपोदप्यतस सर्पानसृजतसो कामयतः प्रजासृजेयेति सद्वितीयमदप्यतस वयागस्य सृजतसो कामयतः प्रजासृजेयेति सतृतीयमदप्यतस गेतम् देक्षितपादमपश्यत्तमवधत्ततो वैद प्रजासृजत यत्तपस्तत्वादेक्षितपादम् वदति प्रजा एव तद्यजमानसृजते यद्वैदेक्षिता मेध्यम् पश्यत्यपास्माद्देक्षाक्रामदिलमस्य हरो व्येत्यबद्धम् मनो दरिद्रम् चक्षुः सूर्यो ज्योतिषाकिश्रेष्ठो दीक्षे मामाहासेरित्याहनास्माद्देक्षामक्रामदिनास्य नीलम् न हरो व्येति यद्वैदेक्षितमभिवर्षति ोषान्तावोचो बलम् दीक्षान्तपोस्य निर्घम् चुङ्गतेर्बलम् धत्तौ जो धत्त बलम् धत्त मामे दीक्षाम् मादपो निर्वधिष्ठेत्याहैतदेव सर्वमात्मम् धत्तेनास्यौ जो बलम् न दीक्षान्नतपो निर्घम् जग्गर्वेदेक्षितस्य देवतासोऽस्मादेतरिहि किरहि वयरिहि जातितमे शरगुम् रक्षायुम् सिहन्तो भद्रादभिश्रेयः प्रेगबृहस्पतिः पुरगेता ते अस्मित्याह ब्रह्म वै देवानाम् बृहस्पतिस्त्वमेवान्वारभते सगेन कुम् सम्पादयत्ते तमगन्मदे भगजनम् पृथिव्या इत्याह देवगजनगृह्येण पृथिव्या आगच्छति यो यजते विश्वे देवा यजुषन्तपूर्व इत्याह विश्वे ह्येतद्देवा जोषयन्ते यद्ब्राह्मणा रक्षामाभ्याम् यजुषा सन्तरम् दगित्याह रक्षामाभ्यागह्येण यजुषा सन्तरति यो यजते राजस्पोषेण समिजामदेमेत्याहासिनमेवैतामाशास्ते एष ते गायत्रो भाग इति मे सोमायब्रूता देशते त्रैष्टु भोजागतो भाग इति मे सोमायब्रूता छन्दो मानाकुम्साम्राज्यम् गच्छेति मे सोमायब्रूताद्यो वे सोमकुम् राजा नकुम्साम्राज्यम् लोकम् गमयित्वा क्रीणादि गच्छति स्वानाकुम्साम्राज्यम् छन्दाकुंसि खलु वे सोमस्य साम्राज्यो लोकः पुरस्तात् सोमस्य क्रया देवमभिमन्त्रयेण साम्राज्यमेवैनम् लोकम् गमयित्वा क्रीणाधिगच्छति स्वानाकुम् साम्राज्यम् यो वेतानो नत्रस्य प्रतिष्ठाम् वेद प्रत्ययप्रतिष्ठति ब्रह्मवादिना वदन्ति न प्राक्ष्यन्ति न जक्वत्यसक्वदानो नत्रम् प्रतिष्ठतीति प्रजापदौ मनसे ब्रूयाग्रे प्रजापदौ त्वामनसि होमे एषावेतानो नत्रस्य प्रतिष्ठाय एवम् वेद प्रत्ययपतिष्ठति यो वाभ्यः प्रतिष्ठाम् वेद प्रत्ययपतिष्ठति यतो मन्येतानभिक्रम्य होश्यामे विरत्यष्ठन्नाश्रावये देशा वाग्भर्योः प्रतिष्ठाय एवम् वेद प्रत्ययपतिष्ठति यदभिक्रम्य जुहुयात् प्रतिष्ठायात्तस्मात् समानप्रतिष्ठदाहो नव्यम् प्रतिष्ठित्येयो वाग्भर्यो स्वम् वेद स्ववानेव भवति सृग्वा अस्य स्वम् वायव्यमस्य स्पञ्चमसोऽस्य स्वम् यद्वायव्यम् वानमदम् वानन्वारभ्याश्रावये स्वादिगात्तस्मादन्वारभ्याश्राव्यस्वादेव नैति यो वेदो मम प्रतिष्ठाप्यस्तोत्रमुपाकरोऽप्यप्रतिष्ठितः स्वमो भवत्यप्रतिष्ठितः स्तोमाप्रतिष्ठितान्यप्रतिष्ठितो यजमानो प्रतिष्ठितो धर्युर्वायव्यम् वे सोमस्य प्रतिष्ठायमसोऽस्य प्रतिष्ठा सोमस्तोमस्य स्तोममुक्थानाम् गृहम् वाजहे पाचमसंवोन्नीयस्तोत्रमुपाकुर्यात् प्रत्येव सोमग्रस्थापयति प्रतिस्तोमम् प्रत्युत्थानि प्रतियजमानस्तिष्ठति प्रत्यध्वर्युः
यज्ञम् वायेतत्सम्भरम् दिगत्स्वामग्रयण्ये पदम् यज्ञमुखगुंहविर्धाने यर्हिहविर्धाने प्राचीरे प्रवर्तये यस्तर्हि तेनाक्षमुपाञ्जाद्यज्ञमुख एव यज्ञमनसन्तनादिप्राञ्चमग्निम् ग्रहरन्त्युपत्ये मारयन्त्यम् वनागंसि प्रवर्तयन्त्यथवा अस्येतधिष्णिजो हीयते सोऽध्यायति सयेश्वरो रुद्रो भूत्वा प्रजा पशोर्यमानस्य समयतोर्यरिः पशुमाप्रीतमुदञ्चन्नयन्ति तर्हि तस्य पशुश्रवणगं हरे तेनैवैनम् भागिनम् करोति यजमानो वा आहवलीयो यजमानम् वा एतद्विकर्षन्ते यदाहवलीया पशुश्रवणगं हरन्ति सवेवस्यान्नर्मन्थ्यम् वा कुर्याद्यजमानस्य सात्मत्वा हि पशोरभदानन्नश्चेताज्यश्च प्रत्या ख्यायमवद्येत्सैव ततः प्रायश्चित्तर्ये पशुम् विमत्स्रीरणयस्तान् कामयेतार्तिमार्च्यङ्गे नमो वृत्तिमच्चर्चाग्नेयान्नमो वृत्तिमेवेषाम् वृङ्क्ते ताजगार्तिमार्च्छन्ति प्रजापतेर्जायमानाः प्रजा जाताश्च या इमाः तस्मै प्रतिप्रवेदयचिहित्वागुम् अनुमन्यताम् इमम् पशुम् पशुपतेते अद्य बध्नाम्यग्ने सुकृतस्य मध्ये अनुमन्यस्व सुयजा यजा मुदृष्टम् देवानामिदमस्तु हव्यम् प्रजानन्तः प्रतिगृह्णन्ति पूर्वे प्राणमङ्गेभ्यः पर्याचरन्तम् स्वर्गय्याधिपतिभिर्देवयानि रोषधेषु प्रतिष्ठा शरीरैः येषामीशे पशुपतिः पशूनाम् चतुष्पदामुदयद्विपदाः निष्क्रीतोऽयम् यज्ञियम् भागमेतुराय स्पोषा यजमानस्य सन्तु ये बध्यमानमनुबध्यमानाभ्येक्षन्तमनसा चक्षुषा च अग्न्यस्तागम् अग्रे प्रमोक्तुदेवः प्रजापतिः प्रजया संविधानः यारण्याः पशवो विश्वरूपा विरूपाः सन्तोपकथेकरूपाः वायुस्तागम् अग्रे प्रमोक्तुदेवः प्रजापतिः प्रजया संविधानः न मुञ्चमाना भुवनस्तरेतो गातुम् धत्त यजमानाय देवाः उपाकृतकम् सजमानै यदस्थाः देवम् देवानामप्येदुपासः नाना प्राणो यजमानस्य पशुना यज्ञो देवेभिः सह देवयानः जीवम् देवानामप्येदुपासः सत्याः सन्तु यजमानस्य कामाः यः पशुर्मायुमकृतोरो वा पद्भिराहते अर्गर्मादस्पादेन सो विश्वाङ्मुञ्जत्वगुंहसः शमिलाद उपेतनयज्ञम् देवेभिरन्वितम् पाशाः पशुम् प्रमुञ्जत बन्धाद्यज्ञपतिम् परि अदितिः पाशम् प्रमुमोत्वेतम् नमः पशुभ्यः पशुपतये करोमि अरातीयन्तमथरम् कृणोमियम् दुष्पस्तस्मिन् प्रतिमुञ्चामि पाशम् त्वामुतेतधिरेहव्यवाहगुंसितम् कर्तारमुदयज्ञियम् च अग्ने सदक्षः सदनुलिः भूत्वाथ हव्याजातवेदोजुषस्व जातवेदोपयागच्छ देवान् त्वगुं हि होता प्रथमो बभूत घृतेन त्वम् तनवो वर्धयस्व स्वाहा घृतगुम् हविरदन्तु देवाः स्वाहा देवेभ्यो देवेभ्य स्वाहा प्राजापत्यादे पशवस्तेषागुम् रुद्रोऽधिपतर्यदेशाभ्यामुपाकरोभ्यामेवैदम् प्रतिप्रोच्यालभत आत्मनो नाव्रस्कायद्वाभ्यामुपाकरोति दिवाभ्यजमानः प्रतिष्ठित्या उपाकृत्य पञ्चजो दिवान्ताः पशवः पशूनेवावरुन्धे मृत्यवेवा येष नीयते यत्पशुस्तञ्जन्वारभेदप्रमायुको यजमान प्राणो यजमानस्य पशुनेत्याहव्यावृत्तै यत्पशुर्मायमकृते जुहोदिशान्नेशमिदारभुपेतनेत्याह यथा यजुरेवैतद्वपायाम् वा क्रियम
मेधोपक्रामजित्वामुतेतधिरे हव्यवाहरिति भवामभिजुहोत्यग्नेरेव मे समवरुन्धे सोऽसुभक्त्वाय पुरस्ताः स्वाहागतयो वा अन्ये देवा उपरिष्टात् स्वाहागतयोऽन्ये स्वाहा देवेभ्यो देवेभ्य स्वाहेत्यभितो भवाञ्जुहोदितानेव भयान् प्रीणाति यो वायथा देवतम् यज्ञमुपचरत्या देवताभ्योऽविष्टते पापीयान् भवति यो यथा देवतम् न देवताभ्याविष्टते पतीयान् भवत्याग्ने यक्षाग्नेर्द्रमभिवृजद्वैष्टव्याहविर्धानमाग्नेय्याश्रुचो वायव्यया वायव्यान्नेन्द्रिया सदो यथा देवतमेव यज्ञमुपचरति न देवता भवति युरज्मिने पृथिवीम् ज्योतिषा सह युनद्विभायुमन्तरिक्षेण ते सह युनद्विभाषकम् सह सौर्येण ते युनद्विस्रो विपुलः सौर्यस्य ते अग्निर्देवता गायत्री छन्दोपागुंशः पात्रमजितोमो देवताः द्रष्टुच्छन्दान्तर्यामस्य पात्रमधीन्द्र देवता जगदी छन्द इन्द्रवायवः पात्रमधिबृहस्पतिर्देवता नष्टुच्छन्दो मित्रावर्णयोः पात्रमस्यश्विनौ देवता पङ्क्तिश्छन्दोऽश्विनोः पात्रमधिचौर्यो देवता बृहते छन्दः शुक्रस्य पात्रमधि चन्द्र देवता सतो बृहते छन्दो मन्थिनः पात्रमधि विश्वे देवा देवतोष्णिः छन्द आग्रहणस्य पात्रमधीन्द्रो देवता कपुच्छन्द मुक्थानः पात्रमधि पृथिवी देवता विराच्छन्दो ध्रुवस्य पात्रमधि इष्टर्गो वा अध्वर्यजमानस्येष्टर्गः खलु वे पूर्वोष्टुः क्षीयत आसंज्ञामन्तात् पाहि कस्याश्चिदभिषस्या इति पुरा प्रादर्णुभागाद्भुयादात्मनगेव जगद्ध्वर्यः पुरस्ताच्छर्म नह्यते शुम्भेषाय त्वोपवेशाय त्वागायत्र्या पृष्टभो जगत्या अभिभूत्यै स्वाहा प्राणापानौ मृत्योर्मापादम् प्राणापानौ मावाहादिष्टम् देवता सुवानेते प्राणापानयोर्व्यायच्छन्ते ये जायुम् सोमः समर्च्छते संवेशाय त्वोपवेशाय त्वेत्याह छन्दागम् सिवेधम् वेश उपवेशच्छन्दोभिरेवास्य छन्दागम् सिवन्ते प्रतिपन्त्याज्यानि भवन्त्यभिजित्ये मरुत्पदे प्रतिपदो विजित्या हे बृहत्रसन्तरे भवत इयम् वा वरसन्तरमसो बृहदाभ्यामेवैनमन्तरे तद्यमावरसन्तरश्वो बृहदद्याश्वादेवेन मन्तरेति भूतम् वा वरसन्तरम् भविष्यत् बृहद्भूताच्चैवैनम् भविष्यदष्टान्तरेति परिमितम् वा वरसन्तरमपरिमितम् बृहत्परिमिताच्चैवैनमपरिमिता सान्तरे स्पर्धे सागुंसगेतज्जमदग्निर्विहव्यमपश्यत्तेन वैरवशिष्ठस्तेन्द्रियम् वीर्यमवृन्दयद्विहव्यगुंसस्य त इन्द्रियमेव वीर्यम् यजमानो भ्रातुर्यस्य वृन्दे यस्य भूयागुंसो यज्ञक्रतमयित्याहुः स देवता वृङ्कयद्यज्ञोमः सोमः परस्ताच्चाभ्यम् गुर्वेदयद्युक्थस्यादिरात्रम् कुर्वेदयज्ञक्रतुभिरेवास्य देवता वृन्देवीयान् भवति निद्राभ्यास्तदेव सुदायम् मे दर्पयत प्राणम् मे दर्पयत पानम् मे दर्पयत ज्ञानम् मे दर्पयत चक्षुर्मे दर्पयत श्रोत्रम् मे दर्पयत मनो मे दर्पयत वाचम् मे दर्पयत आत्मानम् मे दर्पयताङ्गानि मे दर्पयत प्रजाम् मे दर्पयत पशून्मे दर्पयत गृहान्मे दर्पयत गणान्मे दर्पयत सर्वगणम् मा तर्पयत तर्पयत मा गणामे मा विदृषन्नौषधयो वै सोमस्य विशो विषः खलु वैराज्ञः प्रजातोरेश्वर ऐन्द्रस्वामो वै वृथम् भो मनसा सुजाता ऋतप्रजाता भगयिद्वस्याम इन्द्रेण देवेन वेरुध
ేవతమస్భిమానస్ ప్రథమోగంశస్కందేంద్రియం వేద్యం ప్రజా పశోమానసంతోమాస్కాన్ సహ ప్రజయాజేంద్రియం మే వేర్యం మా నిర్వధేరిత్యాశితమే తామాశాస్త్రయేంద్రియస్ వేర్యస్ ప్రజాయే పశో నామ నిర్ఘాయ ద్రక్షశ్చ స్కందపశ్రేమనుగ్రామిమంజయోమనుగస్తపూర్వః తృతీయోనిమను సంచరందం దక్షంగహోమ్యను సప్తహోత్రాః ేవాయ మనుష్యాశేన దేవయశస్వతి మనుష్యేషేమనుష్యేషేయాగస్థానుపద్దిమతో దేవానేవద్దేవయశేనార్పయతి మనుష్యాన్ మనుష్యేషేన దేవయశస్వ దేవేషు భవతి మనుష్య ప్రజ్ఞప్రాజస్వనేపాస్మాన్ వైష్మానవోమీనా విశ్వశంభోః పాపద్రవిడంగ్రహాత్పాయుష్మందస్తః భక్షా శ్యామ విశ్వే దేవా మరుత ఇంద్రో అస్మానస్మిన్ వితీయే సమనేన జహ్యః ఆయుష్మంతః ప్రియమేషాం వదంతో వయం దేవానాగుం సుమతో శ్యామ ఇదం త్రివీయం సమనంగ వేనామృతేనేతమసమేయంత ఏషో ధన్వనాః సువరానధారాస్తుష్టిర్నో అభిలసీ యోనయంతో ఆయతనవతేర్వా అన్యాహుదయో భూయంతేనాయతనా అన్యాయాధారవతేస్తా ఆయతనవతేర్యా సౌమ్యాస్తానాయతనాయమపాదాయాఘారమాఘారేధ్వరోయజ్ఞోయమస్పదే భావోషధేభ్య పశవే నోజనాయ విశ్వస్మై భూతాయాధ్వరోస్తృతమద్దేవ సోమేది సౌమ్యాగేవదాహుతీరాయతనవదేకరో యతనవాన్ భవతి ఏం వేదాథోద్యావా పృథివీ ఏవృతేనవ్యునక్తిదేవ్యుత్రే ఉపజీవనీయ భవత ఉపజీవనీయ భవతి ఏం వేదేషదే రుద్రభాగోయస్త విదేర్గో భక్తిగం భార్యస్కోటకం సువేర్యగం సంవత్సరేనాయ స్వస్తిం మనఃపుత్రేభ్యోదాయభ్యభజత్సనాభానేభ్రహ్మయర్యంబుధంతన్నిరభజత్సాగచ్చత్స్వాభ్రవీత్రమానిరభాగజిన్రవీత్యభ్రవేదంగిరసగిమే సత్రమాసతేజు వర్గం లోకన్న ప్రజానంది బ్రాహ్మణం రోహితేషు వర్గం లోకయ్యం తోయేషాశవస్తాగస్తే దాస్యంతేభ్యోబ్రవేత్రేషు వర్గం లోకయ్యం రుద్రాగచ్చ్రవేన్మ ఇమే పశవైత్యదుర్వేమ్యమివాత్యబ్రవేణేత్యబ్రవేద్యభాస్తో హీయతే మమవేదస్మాద్వేగ్యభాస్తునాభ్రవేద్యజ్ఞేమాభిమగ్ఞస్మాహేతం వంచిన సజ్ఞస్ప్రావమజుహాత్తదో వేదశ్చ రుద్ర పశోన్నాభ్యమన్యదయత్రేతమేవం విద్వా మంచిన సజ్ఞస్రావం జుహో వినదత్ర రుద్ర పశోనభిమన్యతే. వాచో భూయా సంజుష్టో వాచస్పద ఏదేవి వాక్ యద్వాచో మధుమత్తస్మిన్ మాధా స్వాహ సరస్వత్యై స్తోమగం సమర్థయ గాయత్రేణ రథంతరం బృహద్గాయత్ర వర్తని యస్తే దర్శస్కంద దియస్తే అగుంశుర్బాహుచ్యుతో భిషణయోరుపస్థాయ అధ్వర్యోర్వాపర్యస్తే పవిత్రాత్స్వాహాకృతమింద్రాయతంజుహోమి యోర్ద్రప్సో అగుంశః పతితః పృథివ్యాం పరివాపాత్ పురోడాశాత్ కరంభాత్.
धाना सोमान् मन्थिन इन्द्र शुक्रात् स्वाहा कृतमिन्द्रा यतञ्जुहोमि यस्ते दप्सो मधुमागुङ्गिन्द्रियावान् स्वाहा कृतः पुनरप्येति देवान् दिवः पृथिव्याः पर्यन्तरिक्षात् स्वाहा कृतमिन्द्रा यतञ्जुहोमि अध्वर्युर्वा ऋत्विजाम् प्रथमो विद्यते तेन स्तोमो योक्तव्य इत्याहुर्वागग्रेगा अग्रये द्विजगा देवेभ्यो युसोम इरसति प्राणान् पशुष प्रजाम् मयि चक्रमाने चेत्याहवाचमेव तद्यज्ञमुखे युनक्तिवास्तु वा एतद्यज्ञस्य क्रियते यद्ग्रहान् गृहीत्वा वैष्पवमानगम् सर्पन्ति परान् पुनरेत्योपतिष्ठते यज्ञो वे विष्णुर्यज्ञमेव गर्विष्णा त्वन्नो अन्तमः शर्म यच्छत हन्त्या प्रधारामधुश्चुत उत्सङ्गः प्रदे अक्षिरमित्याहय देवास्योपशुश्च दिवदेवास्यैतेनाप्याययति अग्निनायमश्चवत्पोषमेव दिवे दिवे यशसं वीरवत्तमम् गोमागुम् अग्ने विमागुम् अश्वे यज्ञो निर्वत्सखासदमिध प्रमृष्यः इडावागुम् येषो असुरप्रजावान् दीर्घो यपृथुबुद्धः स्वभावान् आप्यायश्वसन्ते इह त्वष्टारमग्रियम् विश्वरूपमुपह्वये अस्माकमस्तु केवलः तन्नस्तु रेपमधपोषयित्वदेवत्वष्टर्विरराणस्य स्व यतो वीरः कर्मण्यस्तुदक्षो युक्तग्रावाजायते देवकामः शिवस्त्वष्टरिहागहि विभुः पोषभुतत्मना यज्ञे यज्ञेन उदवा विषङ्गरूपस्तु भरोवयोधा सृष्टिवीरो जायते देवकामः प्रजान्त्वष्टाविश्यधुनाभिमस्मेऽथा देवानामप्येदुपासः प्रणो देव्यानो दिवः श्रीविभागुम् सगुम् सरस्वदस्तनय्यो विश्वदर्शदः धुक्षेमहि प्रजामिषम् एते सरस्वपूर्मयो मधुमन्तो घृतश्च्युतः तेषाम् ते सुम्नमीमहे यस्य व्रतम् पशवो यन्ति सर्वे यस्य व्रतमुपतिष्ठन्तापः यस्य व्रते पुष्टिपदुर्निविष्टस्तकम् सरस्पन्तमवसे हुवेम युव्यगम् सुपर्णम् वयसम् बृहन्तमपाम् गर्भम् वृषभमोषधीनाम् अभीमता वृष्ट्या तर्पयन्तन्तकम् सरस्पन्तमवसे हुवेम श्रीवालि पृथुष्टुजया देवानामसि स्वसा जुषस्व हव्यमाहुतम् प्रजान्ते विदिदग्भिनः यासुपाणिस्त्वम् गुरिः सुषोमा बहुसूवरि तस्यै विश्वक्रिये हविस्विनी बाल्ये जुहोतन इन्द्रम् वो विश्वतस्परेन्द्रन्नरः असितवर्णाहरयस्तु पर्णामि होपसानादिममुत्पतन्ति तापवर्त्रान् सदनानि कृतादिपृथिवीभृतेर्विद्यते हिरण्यकेशोरजसोऽभिधाये हर्धनिर्वादयिमध्यजीमान् शुचिभ्राजा उषसो न वेदा यशस्पतिरपस्य वो न सत्याः आते सुपर्णा अमिनन्दये वये कृष्णो नो नाम वृषभो यतीदम् शिवाभिर्नस्मयमानाभिनाघात्पतन्तिमिहस्तनयम् जभ्रा वाश्रेव विद्यम् निमादिवत्सन्न मातासि शक्ति यदेषाम् वृष्टिरसर्गे पर्वतश्चिन्महि वृद्धोऽपि भार्यधिवश्चित्सानुरेजतस्वनेवः यत्क्रीडसमरुतरिष्टिमन्द आपयुव सद्धिगेञ्चोधलभ्ये अभिक्रन्दस्तनयगर्भमाधा उदम्बधा परिदीयार्थेन दृशिकम् सुपरिषविषिदन्यञ्चकम् समाभवन्तोद्वदानि पादाः पन्त्याश्रिताग्ने पशुर्नयवसे धामा हयत्ते अजलवना वृष्टन्ति शिक्वसः अग्ने भूरेण तव जादवेदो देवस्वधावो मृतस्य धाम याष्टमाया मायिनाम् विश्वमिन्वत्ते पूर्वे स्कन्दधः पृष्टबन्ध दिवो नो वृष्टिम् मरुतोरदे ध्वम् प्रमिन्वत विष्णा अश्वस्य धाराः
अर्वाणेतेन स्तनयत्रणेक्यपोषिन्द्यन्नसुरः पिण्वन्त्यपो मरुतः सुदानवः पयो घृतवद्विदधे साभुवः आचन्नमिहे विनयन्ति वाजिनमुच्छन्तु हन्ति स्तनयन्तमक्षितम् प्रदो मरुतस्तागुण्यत्तवृष्टिर्ये विश्वे मरुतो जुनन्ति क्रोशादिगर्दा गण्येव दुन्नापेरुञ्जानापत्येव जाया घृते नद्या वा पृथिवे मधुना समक्षतपयस्पदे कृणुतापवोषधीः ऊर्जम् च तत्र सुमतिम् च बिम्बस यत्रा नरो मरुदस्मिन्यथा मधु उदत्यम् चित्राम् पौर्वभृगवच्छुतिमप्रवानमदाहुवे अग्निगुम् समुद्रवाससम् आसवगुंसमितर्यथा भगस्येव भुजिगुम्हुवे अग्निगुम् समुद्रवाससम् हुवे वाजस्वनम् कविम् पर्जन्यक्रन्त्यगुंसः अग्निगुम् समुद्रवाससम् ॐ यो वै पवमानानामन्वारोहान् विद्वान् यजतेन पवमानानारोहजनपवमानेभ्यो वत्स्यते शेनोऽसिका यत्र छन्दानत्वारभे स्वस्ति मासम् पारय सुवर्णोऽसि त्रष्टच्छन्दानत्वारभे स्वस्ति मासम् पारय सखासि जगति छन्दानत्वारभे स्वस्ति मासम् पारयेत्याहैते वै पवमानानामन्वारोहास्ता एवम् विद्वान् पवमानानारोहजिन पवमानेभ्यो वच्छिद्यते यो वै पवमानस्य सन्ततिम् वेद सर्वमायुजे दिनपुरायुषः प्रमीयते पशुमान् भवति विन्दते प्रजाम् पवमानस्य ग्रहा गृह्यन्ते सदा अस्यैते गृहीता द्रोणकलशाधवनीयः पोदभृत्तान् यदगृहीत्वा कुर्यात् पवमानम् विच्छन्द्यार्थम् विच्छिद्यमानमध्वर्योः प्राणो न विच्छिद्येतोपयामगृहीतादि प्रजापदये त्वेति द्रोणकलशमभिवृषेन्द्राय त्वेत्याधवनीयम् विश्वेभ्यस्ता देवेभ्यगिति बोधभृतम् पवमानमेव तत्सन्तनोति सर्वमायुरे दिनपुरायुषः प्रमीयते पशुमान् भवति विन्दते प्रजा त्रीणि वापसवनान्यसतृतीयकम् सवनमवलम्बञ्चनकंश कुर्वन्तमुपाकंशकम् हत्वापाकंशुपात्रेकंशमवास्य तन्त्रदेशवने विसृज्ञाभिषुणुयाद्यदायेनाकंशुमद्यदभिषुणोदितेन ध्येषु सर्वान्येव तत्सवनान्यकंशुमन्ति शुक्रवन्ति समावद्येर्याणि करोद्यद्भौ समुद्रौ विततावजोर्यौ पर्यावर्तेते जठरे वपा तयोः पश्यन्तो अतियञ्जन्यमपश्यन्तस्ते तु नातियञ्जन्यम् द्वे ग्रथसे सदति वस्तके कः केशे विश्वा भुवनानि विद्वान् शिरोधायेत्यशिरम्बसानः शुक्रमादत्ते अनुभारिधार्यै देवावै यद्यज्ञे कुर्वदतसुरा कुर्वदते देवायेतम् महायज्ञमपश्यन्तमदन्वदाग्निहोत्रम् व्रतमकुर्वदतस्माद्विव्रत स्याद्विह्यग्निहोत्रम् जुह्वति पौर्णमासम् यज्ञमग्ने सोमेयम् पशुमकुर्वदधास्यम् यज्ञमाग्नेयम् पशुमकुर्वद वैश्वदेवम् प्रातःसवनमकुर्वद वरुणप्रघासा माध्यन्दिनकम् सवनगुंसागमेधा पितृयज्ञन्त्रम् वरागस्तृतीयसवनमकुर्वदतमेधामसुरा यज्ञमन्वमाजिकागम् सन्तन्नान्वमायन्ते प्रबन्धध्वर्तव्या वा इमे देवा अभूवन् निरितदध्वरस्याध्वरत्वम् ततो देवा अभवन् परासुराय एवम् विद्वान् सोमेन गजते भवत्यात्मना परास्य भ्रातृव्यो भवति परिभोरग्निम् परिभोरिन्द्रम् परिभोर्विश्वान् देवान् परिभोर्मागम् सह ब्रह्मवर्तसेन सनः परस्वशङ्गमेशम् जनागसमर्वदेशगम् राजन्दोषधेभ्योच्छिन्नस्य देर्यपदे सुवीर्यस्य रागस्पोषस्य च लितारस्याम तस्य मेरा स्वरस्य ते भक्षी गतस्य च इदमन्मृजे
प्राणायमेवच्चोदावच्चसे पपस्वापानाय व्यानाय वाचे दक्षक्रतुभ्याम् चक्षुभ्याम्येवच्चोदो वर्चसे पवेथाविश्रोत्रायात्मनेभ्यायुषे वीर्याय विष्णोरिन्द्रस्य विश्वेषाम् देवानाम् जठरमसि वर्चोदा मे वर्चसे पपस्व कोशिको नाम कस्मै त्वाकाय त्वायम् त्वासो मे नातीतृपञ्जम् मेनामेवदगुंसु प्रजाः प्रजया भूयाशगुंसु वीरो वीरैः सुवर्त्या वर्चसा सुपोषः पोषेर्विश्वेभ्यो मे रूपेभ्यो वर्चोदा वर्चसे पमस्वतस्य मेरा स्वतस्य च भक्षी यतस्य च इदमन्मृजे भूषण्णवेक्ष देश वै पात्र्यः प्रजापतिर्यज्ञः प्रजापतिस्तमेव तत्पयति सजेनम् तत्त्वाभूत्याभिपवदे ब्रह्मवर्चसकामो वेक्ष देश वै पात्र्यः प्रजापतिर्यज्ञः प्रजापतिस्तमेव तत्पयति सजेनम् तत्त्वा ब्रह्मवर्चते नाभिपवद आमयाव्यवेक्ष देश वै पात्र्यः प्रजापतिर्यज्ञः प्रजापतिस्तमेव तत्पयति सजेनम् दत्त आयुषाभिपवते दैष वै पात्र्यः प्रजापतिर्यज्ञः प्रजापतिस्तमेव तर्पयति सजेनम् दत्तः प्राणापानाभ्याम् वाचो दक्षक्रतुभ्याम् चक्षुर्भ्याकिश्रोत्राभ्यामात्मनोऽङ्गेभ्यायुषोऽन्तरेदिताय प्रथम्बति स्वस्तिर्विघ्नः स्वस्तिः परशुर्वेदिः परशुर्नः स्वस्तिः यज्ञिया यज्ञकृतस्थज मास्मिन् यज्ञमुपह्वयध्वमुपमाद्यावापृथिवे क्वयेतामुपास्तावः कलश स्वामो अग्निरुपदेवा उपयज्ञमुपमाहोत्रा उपहवे क्वयन्तान्नमो मखघ्ने मखस्य मायुषोर्यादित्याहवनीयमुपतिष्ठते यज्ञो वै मखो यज्ञम् वावसदहन्तस्मागेव नमस्कृत्य सुरः प्रसत्पत्यात्मनो नमो रुद्राय मखघ्ने नमस्कृत्या मा पाहीत्याग्नेन्तस्मागेव नमस्कृत्य सदप्रसत्पत्यात्मनो नार्थेन महीन्द्राय मखघ्न इन्द्रियम् मे वीर्यम् मा निर्वधेरिति होत्रेयमाशिषमेवैतामाशास्त्रेन्द्रियस्य वीर्यस्या निर्घाता यया वै देवता सदस्यार्तिमार्पयम् जयस्ता विद्वान् प्रसर्पदिन सदस्यार्तिमार्क्षति नमोऽग्ने मखघ्नैत्याहैता वै देवता सदस्यार्तिमार्पयम् पिताय एवम् विद्वान् प्रसर्पदिन सदस्यार्तिमार्क्षति दृढेष्ठ शिथिरे समीचे मागुंहदस्पादगुंसो यो मा देवो दिव्यादगुंहदस्पादु वायुरन्तरिक्षादज्ञः पृथिव्यायमः पितृभ्यः सरस्वते मनुष्येभ्यो देवी द्वारो मा सन्ताप्तन्नमः सरसे नमः सरसस्वदये नमस्तकेना पुरोगानाम् चक्षुषे नमो दिवे नमः पृथिव्या अहे देहि सव्योदरस्तिष्ठान्यस्य सदने शीलयो पाकतरमुन्निपदबुधुद्वदश्चकेशम् पातम् माद्यावापृथिवीरद्यान्नस्तदो मे प्रसत्पन्तम् पितरो न प्रसत्पन्ति तगेन मे स्वराहिगंसितो सरः प्रसर्पदक्षिणार्थम् परे क्षेदागन्धपितरः पितृमाणहम् युष्माभिः भूयासगम् सुप्रजसोमयाजोऽयम् भूयास्ते दितेभ्यगेव नमस्कृत्य सदः प्रसत्पत्यात्मनो नात्यै भक्षे हिमाविषदेर्ध्यायुक्ताय सन्तनुक्ताय रायस्पोषाय वर्चसे सुप्रजा स्वाये हि वसो पुरावसो प्रियो मे हृदास्यश्विना स्वा बाहुभ्याकम् सङ्ख्यातम् नृजक्षसन्ता देव सोम सुचक्षा अवक्षेषम् मन्त्रा विभोधिक्षेतुर्यज्ञानाम् भाग्युषाणा सोमस्य तृप्यतु मन्त्राः सर्वाच्यति किरणाहतशे भाग्युषाणा सोमस्य तृप्यत्ते हि विश्वदर्शने सम्भोर्मयोभस्वस्तिमा हरिवर्णः प्रदरक्षत्वे रक्षाय राजस्पोषाय सुवीरतायै मामाराजन्दिभिषो मामेहाद्युत्विषावधी वृषणे सुष्मायायुषे वर्तसे
वसुमद्गणस्य सोमदेवतेमधिविदः प्रातस्य वनस्य गायत्र छन्दस इन्द्रपेदस्य नराशकंसपेदस्य पितृपेदस्य मधुमतः उपहोदस्योपहूतो भक्षयामि रुद्रमद्गणस्य सोमदेवतेमधिविदो माध्यन्दिनस्य शवनस्य त्रिष्टच्छन्दस इन्द्रपेदस्य नराशकंसपेदस्य पितृपेदस्य मधुमतः उपहोदस्योपहूतो भक्षयाम्यादित्यमद्गणस्य सोमदेवतेमधिवि तृतीयस्य समनस्य जगदीशन्दस इन्द्रपेदस्य नराशगुंसपेदस्य पितृपेदस्य मधुमदमुपहोदस्योपहूतो भक्षयामि आप्यायस्व समेदुते विश्वदस्वामवृष्मियम् भवावाजस्य सङ्गते हिन्वमेगात्रा हरिवो गणान् मे माविदीदृशः शिवो मे सप्तर्षेनुपतिष्ठ स्वमामे वाङ्नाभिमतिगाः अपाम सोममृता भौमादश्मज्योतिरभिधामदेवान् किमस्मान् कृणपदरादित्यमुधोर्तिरमृतमर्त्यस्य यन्म आत्मनोमिन्दाभोदग्न्यस्तत्पुनराः जातवेदा विचर्षणिः पुनरग्निश्चक्षुरधात्मनरेन्द्रा बृहस्पतिः पुनर्मे अश्विना युवम् चक्षुराधत्तमक्ष्योः निष्टयजुषस्ते देव सोमस्तुतस्तोमस्य शस्तोक्षस्य हरिवद इन्द्रपेदस्य मधुमद उपहोदस्योपहूत भक्षयामि आपोर्यास्थामापूरयतः प्रजया च धनेन च एतत्ते कृतये चत्वामन्वेतत्ते पितामह प्रपितामहये चत्वामन्वत्र पितरो यथा भागम् मन्तद्धन्नमोऽभः पितरो रथाय नमोऽभः पितरः सुष्माय नमोऽभः पितरो जीवाय नमोऽभः पितरः स्वधाये नमोऽभः पितरो मन्यवे नमोऽभः पितरो घोराय पितरो नमो भोजयेतस्मिल्लोके स्थयुष्माकस्ते नृयेऽस्मिल्लोके मान्ते नृयेतस्मिल्लोके स्थयूयम् देहाम् वसिष्ठा भूयास्तयेऽस्मिन् लोके हन्ते वसिष्ठो भूया सम्प्रजापदेन त्वदेतान्यो विश्वा जातानि परितापभूव यत्कामास्ते जुहुमस्तन्नास्तु वयज्ञस्यामपदयोरयीनाम् देवकृतस्तेन सो भयजनमसि मनुष्यकृतस्तेन सो भयजनमसि पितृकृतस्तेन सो भयजनमस्यक्सुधौतस्य नामदेवदेभिस्सुतस्येष्टयजुषस्तुतस्तोमस्य शस्त्वार्थस्तिको भक्षो अश्वसनर्यो गोदस्य ते पितृभक्षम् कृतस्योपहूतस्योपहूतो भक्षयामि महीनाम् पयोसि विश्वेषाम् देवानाम् तनोरुध्यासमद्यपृषदीनाम् ग्रहम् पृषदीनाम् ग्रहोऽसि विष्णोर्हृदयमस्तेकमिष विष्णुस्त्वान् विजक्रमे भूतिर्दध्रानृतेन वर्धतान्तस्य मेष्टस्य वेदस्य द्रविणमागम्या ज्योतिर्भिवेश्वानरम् वृष्टये दुग्धम् यावते द्यावा पृथिवीम हित्वा यावच्च सप्तसिन्धवो विदस्थुः सामन्तमिन्द्रते ग्रहकम् सहोर्जागृह्णाम्यस्तृतम् यत्कृष्टस गुणः पृषराज्यमवमृषे श्रोत्रा अस्य प्रमायुका स्वर्यच्छ्वावमृषे चतुष्पादोऽस्य पशवः प्रमायुका स्वर्यस्कन्दे द्विजमानः प्रमायुगस्यात् पशवो वै पृषराज्यम् पशवो वा एतस्य स्कन्दम् धियस्य पृषराज्यज्ञस्कन्दधियत्पृषराज्यम् पुनर्गृह्णादि पशूनेवा स्वै पुनर्गृह्णादि प्राणो वै पृषराज्यम् प्राणो वा एतस्य स्कन्दधियस्य पृषराज्यज्ञस्कन्दधियत्पृषराज्यम् पुनर्गृह्णादि प्राणमेव स्वै पुनर्गृह्णादि हिरण्यमवधाय गृह्णात्यमृतम् वे हिरण्यम् प्राणः पृषराज्यमृतमेवास्य प्राणे दधाति शतमानम् भवति सदा यः पुरुषः शतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठत्य स्वमवघ्रापयति प्राजापत्यो वा अश्वः प्राजापत्यः प्राणस्वादेवास्मै योने प्राणम् निर्मिमे देविवागेतस्य यज्ञश्छिद्यते यस्य पृषराज्यज्ञस्कन्दति वै तव्यच्च पुनर्गृह्णादि यज्ञो वै वैष्णव्यज्ञेनैव यज्ञकम् सन्तनोति
देवसवितरेदत्ते प्राहतत्प्रज सुवप्रजयज बृहस्पतिर्ब्रह्मायुष्मत्यारिचोमागाततनोपाक्षान्नः सत्याव आशिषः सन्तु सत्या आमोदय ऋतम् च सत्यम् च वदनस्तुतदेवस्य सवितः प्रथमे स्तुतस्य स्तुतमस्योर्जम् मत्यज्ञस्तुतम् दुहामास्तुतस्य स्तुतम् गम्याक्षस्त्रस्य शस्त्रमस्योर्जम् मत्यगम् शस्त्रम् दुहामा शस्त्रस्य शस्त्रम् गम्यादिन्द्रियावन्तो वनामहे सुक्षेमहि प्रजामिषम् सा मे सत्याशेर्देवेषु भूयात् ब्रह्मवर्चसम् आगम्यात् यज्ञापभोवसाभोवस प्रजज्ञे समावृधे सदेवानामधिपजर्बभोवसो अस्माकम् अधिपतिम् करोतु वयज्ञस्यामपतयोरयीणाम् यज्ञा वा वै यज्ञपतिम् दुहे यज्ञपजर्वा यज्ञम् दुहे स यस्तुतशस्त्रयोर्दोहमविद्वालयजते यज्ञानुहेतयिष्ट्वा पापीयान् भवति येन योर्दोऽहम् विद्वालयजते स यज्ञम् दुहे स इष्ट्वापसीयान् भवति स्तुतस्य स्तुतमस्योर्जम् मह्यज्ञस्तुतम् दुहामास्तुतस्य स्तुतम् गम्याच्छस्त्रस्य शस्त्रमस्योर्जम् मह्यगम् शस्त्रम् दुहामा शस्त्रस्य शस्त्रम् गम्यादित्या हैषवे स्तुतशस्त्रयोर्तो हस्तय एवम् विद्वान् यजते दुहगेव यज्ञमिष्पावसीयान् भवति शयनाय पत्मने स्वाहावत्सयमभिगोर्ता गणमोऽभिष्टम् भागधर्मणे स्वाहावत्सयमभिगोर्ता गणमः परिधये जनप्रसनाय स्वाहावत्सयमभिगोर्ता गणम ऊर्जे होत्राणाग स्वाहावत्सयमभिगोर्ता गणमः पयसे होत्राणाग स्वाहावत्सयमभिगोर्ता गणमः प्रजापदये मनभे स्वाहावत्सयमभिगोर्ता गणमऋतमृतमाः सुवर्भा स्वाहावत्सयमभिगोर्ता गणमस्त्रम् पन्था गुंहात्रामधोऽघृतस्य यज्ञपतिमृषयेन साहुः प्रजानिर्भक्तानुसव्यमानामधव्यो स्तोकावपतोरराध सन्नस्ताभ्यागम् सृजत विश्वकर्मा घोरारिषयो नमो अस्त्वेभ्यः चक्षुषयेषाम् मनसश्च सन्धो बृहस्पतये महिषद्युमम् नमः नमो विश्वकर्मणे समुपात्तस्मानन्यान् समपान्मन्यमानः प्राणस्य विद्वान् समरेण धीरगेणश्च कृपान्महिबद्धगेषाम् तम् विश्वकर्मन् प्रमुञ्च स्वस्तये भक्षयन् वो नवसोऽन्यादुः यानग्नयोऽन्वतप्यन्तधिष्ट्या इयम् तेषामवया दृष्ट्ये सृष्टिन्नस्तान् कृणोति विश्वकर्मा नमः पितृभ्यो अभियेनो अक्षणयज्ञकृतो यज्ञकामासु देवाकामा वो दक्षिणान्ननेमि ममानस्तस्मादेन सः पापयिष्टा यावन्तो मे सदस्यास्ते सर्वे दक्षिण्यास्तेभ्यो यो दक्षिणान्नये दैभ्यो विश्चेदयद्वेष्वकर्मणानि जुहोति सदस्यामेव तत्प्रीणा तस्मै देवासोपपुषे चिकित्सदयमाशिरा दम्पती वा मम स्मृतः पुमान् पुत्रो जायते विन्ददेवस्पथ विश्वे अर्पागेधते गृहः आशीर्दाया दम्पती वा मम स्मृता वरिष्ठो रायः सजतागुम् समोकसा याशि यत्सन्दुग्धम् कुम्भ्या सहेष्टेन या मन्नमतिम् जहादुसः सर्पग्रीरी पीवर्यस्य जाया पीवानः पुत्रा अकृशासो अस्य सहजा नर्यस्वमखस्य मानयिन्द्रायाशिलकम् सह कुम्भ्यादाय आशेन्मनोज्ञमुदसु प्रजास्त्वमिषम् दधा दुद्रविनगम् सवर्तसम् सञ्जयम् क्षेत्राणि सहसाहमिन्द्रगन्वानो अन्यागम् अधरान् सवर्तान् भूलमसि भूते माधामुखमसि मुखम् भूया सन्त्या वा पृथिवेभ्याम् त्वा परिगृह्णामि विश्वे त्वा देवावेश्वानरा प्रत्यावयन्ति दिविदेवाम् जगुंहान्तरिक्षेमयागम् च पृथिव्याम् पार्थिवाम् ध्रुवम् ध्रुवेण हविषावसोमन्नयामसि यथा नः सर्वमिद्यगदयक्ष्मकम् सुमना असत् यथा न इन्द्रगिद्विषः केवले सर्वाः समनसः करत् यथा नः सर्वायुद्विषोऽस्माकम् केवले रसन्
यद्वै होताध्वर्यमभ्याक्वयदेवद्रमे नमभिप्रवर्तयत्युच्छसा इत्याह प्रादस्वनम् प्रजगेद्यत्रेण्येतान्यक्षराणि त्रिपदा गायत्री गायत्रम् प्रादस्वनम् गायत्र्यैव प्रादस्वने वज्रमन्तर्धत्त उत्थम् वाचेत्याहमाध्यन्दिनकम् स्वनम् प्रजगेद्यत्वान्येतान्यक्षराणि चतुष्पदाष्टभम् वाध्यन्दिनकम् सवनम् दृष्टुभैवमाभ्यन्दिने सवने वज्रमन्तर्धत्तमुक्थम् वाजेन्द्रायेत्याह तृतीय सवनम् प्रजगेर्य सप्तैतान्यक्षराणि सप्तपदाशक्परेशा परावज्रावज्रेणैव तृतीय सवने वज्रमन्तर्धत्ते ब्रह्मवादिना वदन्ति सत्त्वाध्वर्यस्याद्योयसा सवनम् प्रतिहरे छन्दायम् शिवम् पादयेत्येन प्रादस्तवन आत्मन्दधीतेन्द्रियम् माध्यन्दिने सवने पशोगस्तृतीयसवनैत्युक्षसा इत्याह प्रातस्तवनम् प्रतिगेर्यत्रेण्येतान्यक्षराणि त्रिपदा गायत्री गायत्रम् प्रातस्तवनम् प्रातस्तवन एव प्रतिगरे छन्दागम् सम्पादयत्यसोते जो वै गायत्री तेजः प्रातस्तवनम् तेज एव प्रातस्तवन आत्मन्धत्त उत्थम् वाचेत्याह माध्यन्दिनकम् सवनम् प्रतिगेर्य एतान्यक्षराणि चतुष्पदाष्टभम् माभ्यन्तिनकम् सवनम् माभ्यन्तिनगेव सवने प्रतिगरे छन्दाकम् सम्पादयत्यथो इन्द्रियम् वै त्रिष्टगन्द्रियम् माभ्यन्तिनकम् सवनमिन्द्रियमेव माभ्यन्तिने सवन आत्मन्धत्त उक्थम् वाचेन्द्रायेत्याहृदयम् प्रतिगेर्य सप्तैतान्यक्षराणि सप्तपदाशक्परेशात्परापशवो जागदम् तृतीयसवनम् तृतीयसवन एव प्रतिगरे छन्दागम् सम्पादयत्यथो पशवो वै जगति पशवस्तृतीयसवनम् पशो नैव तृतीयसवन आत्मन्धत्ते यद्वै होताध्वर्यमभ्याह्वयत आव्यमस्मिन् दधाति तद्यन्नापहनीत पुरास्य संवत्सर गृह आवेदीरक्षोगम् सामोदयिवेद प्रत्याह्वयते तेनैव तदपहते यथा वा आयताम् प्रतीक्षर एव मध्वर्यः प्रतिकरम् प्रतीक्षरे गतभिप्रतिगृह्णीयाथयथया समर्च्छते तादृगेव तद्यतद्धत्याल्लोप्येत यथा धावद्यो हीयते तादृगेव तत्प्रवाहुग्वा ऋत्विजामुद्गीथा उद्गीथगेवोद्गातृणामृतः प्रणवमुक्तचकुंशिनाम् प्रतिगाध्वर्यो नाय एवम् विद्वान् प्रतिगृणात्यन्नाद एव भवत्यास्य प्रजायाम् बाजे जायत इयम् वै होतासावद्ध्वर्यो यदासीनश्वगुम् सत्यस्यागेव तद्भोता नैत्यास्तगिबहीयमथो इमामेव तेन यजमानो यत्तिष्ठम् प्रतिघृणात्यमुष्यागेव तदध्वर्यन्नैति तिष्ठति वक्यसावसो अमोमेव तेन यजमानो यदासीनश्वगुम् सति तस्मादितः प्रदानम् देवा उपजीवन्ति यत्तिष्ठम् प्रतिघृणादि तस्मादमुदः प्रदानम् मनुष्या उपजीवन्ति यत्प्राणासीनश्वगुम् सति प्रत्यङ्गिष्ठम् प्रतिघृणादि तस्मात् प्राचीनमूलेतो धीयते प्रतीजे प्रजा जायन्ते यद्वै होताध्वर्यमभ्याह्वय देवद्रमेणमभिप्रवर्तयति पराङावर्त देवद्रमेव तन्निकरोति उपयामगृहेतोभाक्षसदशिवाक्पाभ्याम् त्वाकृतुपाभ्यामस्य यज्ञस्य ध्रुवस्याध्यक्षाभ्याम् गृह्णान्युपयामगृहेतो श्रुतसदशक्षुष्पाभ्याम् त्वाकृतुपाभ्यामस्य यज्ञस्य ध्रुवस्याध्यक्षाभ्याम् गृह्णान्युपयामगृहेतोऽभिश्रुतसदशि श्वाप्रभाभ्याम् त्वाकृतुपाभ्यामस्य यज्ञस्य ध्रुवस्याध्यक्षाभ्याम् गृह्णामि देवेभ्यस्त्वा विश्वदेवेभ्यस्त्वा विश्वेभ्यस्त्वा देवे
ఇంద్రభ్యో విష్ణవరుక్రమేష దే సోమస్తగం రక్షస్వతంతే దుశ్చక్షామానక్షన్మయమసుర్వాజం మే పాహిమయమసుర్విరద్వసుక్షుష్పాశ్చక్షుర్మే పాహిమయమసుసంయద్వసుశ్రోత్రమాశ్రోత్రం మే పాహి భూరశ్రేష్ఠోరస్మీనాం ప్రాణవాః ప్రాణం మే పాహి భూరశ్రేష్ఠోరస్మీనామపానమాపానం మే పాహి యోన ఇంద్రవాయోమిత్రావరుణావస్మినామభిదాశుభ్రాదుర్యముత్పిపేతేయుభస్పతి అగ్నేత్రే దేవాజినాత్రే శతస్థా విశ్రస్తే జిహ్వారిజాత పూర్వే తిస్రౌదే తనవో దేవమాతాస్తాభిర్న పాహి గిరో అప్రయుచ్ఛన్ సంభాం కర్మణా సమిషాహి నోమీంద్ర విష్ణో అపసస్పారే అస్య యజ్ఞంద్రవిణంత సప్తమరిష్టేర్న పదిభిః పారయంత ఉపాదిజ్య సర్ణపరాజిగే ఛేదపరాజిగ్యే కదరశ్చనైనా ఇంద్రశ్చ విష్ణోయదపస్పృథేథాం త్రేధాదహస్రం వితదైరయేథాం హేమ్యాయోగం శితవజాతవేజస్తిస్ర ఆజానీ ఋషసస్తే అగ్నే తాభిర్దేవానామవో యక్షు విద్వానథా భవయజమానాయశయ్యో అగ్నిస్త్రేణి త్రిధాతోన్యాక్షేది విదథా కవిః సత్రేకం రేకాదశాకం ఇహ యక్షత్ర విప్రయచ్చన విప్రోధూత పరిష్కృత నభందామన్యకే సమే ఇంద్రావిష్ణోదృగం హితా శంబరస్య నవపురో నవతిష్టం శతం వర్జున సహస్రం చ సాకం హతో ప్రత్యసురస్య వీరా ఉత మాతామయషమన్వేన జమీత్వా జహతి పుత్ర దేవాః అథాబ్రవే వృత్తమింద్రో హనిష్యాన్ సఖే విష్ణో వితరం విక్రమస్వ ఓం అగ్నే తేజస్మిన్ తేజస్వే త్వం దేవేషు భూయాస్తేజస్పందం మామాయుష్మందం వర్త్యస్పందం మనుష్యేషు గురు దీక్షాయే జత్వా తపదశ్చ తేజసేజు హోమిజేజో విదసి తేజో మామాహాజేన్మాహం తేజోహాసిషం మామా తేజోహాసీంద్రో యస్మిన్నోజస్మే త్వం దేవేషు భూయా ఓజస్పందం మామాయుష్మందం వర్త్యస్పందం మనుష్యేషు గురు బ్రహ్మ మామాహాసేన్మాహమోజోహాసిషం మామామోజోహాసే సూర్యభ్రాజస్మిన్ భ్రాజస్మే త్వం దేవేషు భూయాభ్రాజస్పందం మామాయుష్మందం వర్త్యస్పందం వృష్టేషు గురుభాయోశ్చత్వాపాంచభ్రాజసే జుహోమి సువర్మిదసివర్మామాహాసేన్మాహకం సువరహాసిషం మామాగం సువరహాసేన్ మయి మేధాం మయి ప్రజాం మయి యజ్ఞస్తేజో దధాతు మయి మేధాం మయి ప్రజాం మయీంద్రగింద్రియం దధాతు మయి మేధాం మయి ప్రజాం మయి సూర్యోభ్రాజో దధాతు వాయుర్హిం కర్తాగ్నిః ప్రస్తోతా ప్రజాపతిః సామ బృహస్పతిర్గాతా విశ్వే దేవా ఉపగాతారో మరుదః ప్రతిహర్తార ఇంద్రో నిధనందే దేవా ప్రాణభృతః ప్రాణం మయి దధత్వే తద్వే సర్వమధ్వర్యుర్మాగుర్మణ్యుద్గాతృభ్యముపాకరో విదే దేవా ప్రాణభృతః ప్రాణం మయి దధత్వేత్యాహైతదేవ సర్వమాత్రం ధత్తగిడా దేవహోర్మును యజ్ఞనేర్బృహస్పతి విశ్వే దేవాస్ పృథివీమాధర్మాహిగంసే మధుమనిష్యే మధుజనిష్యే మధుమక్ష్యామి మధువదిష్యామి మధుమదేం దేవేభ్యోమాజముద్యాసగంసశ్రోషేణ్యాహం మనుష్యేభ్యస్తం మా దేవాహవంతు శోభాగై పితరోనుమదంతో వసవస్వా ప్రవృహంతు గాయత్రేణ ఛందసాగ్నే ప్రియం పాశముపేహి రుద్రా స్వా ప్రవృహంతుత్రైష్టుభేణ ఛందసేంద్రస్య ప్రియం పాశముపేహ్యాదిత్యా స్వా ప్రవృహంతు జాగదేన ఛందసా విశ్వేషాం దేవానా
सौपे हिमांदासुते शुक्र शुक्रमासो नामि भंदना शुपोतना सुनोतना सुमेशी सुमेशी शुभासु शुक्रेश शुक्रासुते शुक्र शुक्रमासो नामि शुक्रंते शुक्रेण गृह्णाम्यह्नारूपेण सूर्यस्य रश्मिभिः आस्मिन्नुग्राजिच्य वर्धिवोधारा असश्चत गुहगम् लोकम् वृषभस्य रोचते बृहत् सोमः सोमस्य पुरोगा शुक्रः शुक्रस्य पुरोगा यत्ते सोमादाभ्यन्नाम जागृतस्मै ते सोम सोमायस्माहोषित्वम् देव सोमगा यत्रेण छन्दसाग्ने प्रियम् पाथो अपि हिमसीत्वम् देव सोमत्रैष्टुभेन छन्दसेन्द्रस्य प्रियम् पाथो अपि यस्मत्सखा त्वम् देव सोम जागतेन छन्दसा विश्वेषाम् देवानाम् प्रियम् पाथो अपि ह्यानः प्राणगेतु परावत अन्तरिक्षाद्दिवस्परि आयुः पृथिव्याद्यमृतमसि प्राणाय त्वा इन्द्राग्ने मे वर्च कृणुताम् वर्च स्वामो बृहस्पतिः वर्चो मे विश्वे देवा वर्चो मे धत्तमश्विना दधम् मे वायदेवनवोचत् ब्रह्माणि मे ऋतते परिविश्वानि काव्या मे विश्वक्रमि वा भवति एतद्वा अपाण्डामधेयम् गुह्यम् यदा धावामान्दासुते शुक्र शुक्रमाधो नामेत्याहापामेव नामधेयेन गुह्येन दिवो वृष्टिमवरुन्धे शुक्रम् ते शुक्रेण गृह्णामेत्याहैतद्वा अह्नरूपम् यद्रात्रः सूर्यस्य रश्मयो वृष्ट्या गीषतेऽह्नगेव रूपेण सूर्यस्य रश्मभिर्दिवो वृष्टिम् चावयत्यास्मिन्नुग्राजिच्य वरि त्याह यथा यजुरेवेदत्तभुहगम् रूपम् वृषभस्य रोचते बृहदित्याहैतद्वा अस्य गृहगम् रूपम् यद्वृष्टे रूपेणैव वृष्टिमवरुन्धे यत्ते सोमादाभ्यन्नामजाग्रवेत्याहैषः मे हविषा हविर्यजदियोदाभ्यम् गृहेत्वा सोमाय जुहोदिपरावागेतस्याय प्राणगे दुयोगम् सङ्गृह्णाः प्राणगे दुपरावदगित्या आयुरेव प्राणभात्मम् धत्ते मृतमसि प्राणाय त्वेति हिरण्यमभिव्यनत्यमृतम् वै हिरण्यमायः प्राणोमृतेनैवायुरात्मम् धत्ते समानम् भवति सदायः पुरुषः शतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठत्यपमुपस्पृशभेषजम् वा आपो भेषजमेव कुरुते वायुरसि प्राणो नाम सवितुराधिपत्ये पानम् मे दाश्चक्षुरसि श्रोत्रम् नाम धातुराधिपत्य आयम् मे दालोपमसि वर्णो नाम बृहस्पतेराधिपत्ये प्रजाम् मे दाहृतमसि सत्यम् नामेऽन्धस्याधिपत्ये क्षत्रम् मे दाभूतमसि भव्यम् नाम पितृणामाधिपत्ये पामोषधीनाम् गर्भम् धारृतस्य त्वा व्योमनृतस्य त्वा विभोमनृतस्य त्वा धर्मनृतस्य त्वा सत्यायत्तस्य त्वा ज्योतिषे प्रजापदर्भिराजमपश्यत्तया भूतम् च भव्यम् चिरो तथाज्ञमदग्रस्तमसावश्यत्तया वेषप्रश्ने कामानसृजप्रश्नेनाम् प्रश्यत्तम् यत्प्रश्नयो गृह्यन्ते प्रश्नेनैव गैः कामानयजमानोऽवरुन्धे वायनसि प्राणो नामेत्याह प्राणापानामेव वरुन्धे चक्षुरधिश्रोत्रन्नामे त्याहायुरेवावरुन्धे रूपमसि वर्णो नामे त्याह प्रजामेवावरुन्धरितमसि सत्यन्नामे त्याह क्षत्रमेवावरुन्धे भूतमसि भव्यन्नामे त्याह पशवो वा अपामोषधीनाम् गर्भः पशुमेवावरुन्ध एतावद्वे पुरुषम् परितस्तदेवावरुन्धरितस्य त्वा व्योमन इत्याहेयम् वा ऋतस्य व्योमे मामेवाभिजयप्रदस्य त्वा विभोमन इत्याहान्तरिक्षम् वा ऋतस्य विभोमान्तरिक्षमेवाभिजयत्रदस्य त्वा विधर्मन इत्याहद्यौर्वा
ततस्य विशर्मजवमेवाभिजयत्रतस्य त्वा सत्यायेत्याहदिशोपाहृतस्य सत्यम् दिशगेवाभिजयत्रतस्य त्वा ज्योतिषमित्याह सुवर्गो वि लोकहृतस्य ज्योतिस्तुवर्गमेव लोकमभिजयत्येतावन्तो मे देवलोकास्तानेवाभिजयति दश सम्पद्यन्ते दशाक्षला विराडन्नम् विराट् विराज्येवान्नाद्य प्रतिष्ठते देवावलीयज्ञेनावारुन्धतत्परेरवारुन्धतत्पराणाम् परत्वम् यत्परे गृह्यन्ते देवयज्ञेनावरुन्धे तस्यावरुद्धेयम् प्रथमम् गृह्णाति ममेव तेन लोकमभिजयति यन् द्वितीयमन्तरिक्षम् तेन यन् तृतीयममुमेव तेन लोकमभिजयति यदेते गृह्यन्त येषाम् लोकानामभिजित्या उत्तरे स्पः समुदार्वाञ्चरिक्यन्ते लोकान् पुनरिमम् लोकम् प्रत्यपलोहम् जयत्वोर्वेष्पः स्मितः परान् चोधिक्यन्ते तस्मादितः पराञ्जलिमे लोकायदुत्तरेष्पः समुतोर्वाञ्चोधिक्यन्ते तस्मादमुतोर्वाञ्च इमे लोकास्तस्मादयातयाम् नो लोकान् मनुष्या उपजीवन्ते ब्रह्मवादिनो वदन्ति कस्मात् सत्यादभ्यवोषधयः सम्भवन्त्योषधयो मनुष्याणाम् प्रजापतिम् प्रजान प्रजायन्दगिति परानन्विति ब्रूया यद्गृह्णात्यद्भ्यस्तौषधेभ्यो गृह्णामे तस्मादभ्यमोषधयः सम्भवन्ति यद्गृह्णात्योषधेभ्यस्त्वा प्रजाभ्यो गृह्णामे तस्मादोषधयो मनुष्याणामयद्गृह्णाय प्रजाभ्यस्त्वा प्रजापतये गृह्णामे तस्मात् प्रजापतिम् प्रजा अनुप्रजायन्ते प्रजापतिर्देवासुरानसृजत तदनु यज्ञोऽसृजत यज्ञम् छन्दाकम् स्थिते विश्वम् चोऽव्यक्रामन् सोऽसुरानु यज्ञोपाक्रामद्यज्ञम् छन्दाकम् स्थिते देवामनङ्गामेवाभिदमभूवन यद्वयज्ञस्मयुते प्रजापतिमुपाधावन् स्वाभ्रवे प्रजापतिश्छन्दसाम् वीर्यमादाय तद्दः प्रदास्यामे छन्दसाम् वीर्य यच्छत्तरुन्दागस्य पाक्रामञ्छन्दागुंसयज्ञस्ततो देवा अभवन् परासुराय एवम् छन्दसाम् वीर्यम् वेदाश्रावयास्तस्रौ षड्जगे कामहेषकालो भवत्यात्मना परास्य भ्रातव्यो भवति ब्रह्मवादिना वदन्ति कस्मैकमद्धर्युधाश्रावयते छन्दसाम् वीर्यायजब्रोया वेदद्वे छन्दसाम् वीर्यमाश्रावयास्तस्रौ षड्य जगे गजामहे मुषट्कारो एवम् वेद स वीर्यैरेव छन्दभिरर्चति यत्किञ्चार्चति यदिन्द्रो वृत्रमहन्नमेऽध्यम् तद्यद्यति न पापपदमेऽध्यन्तर्थकस्मादेन्द्रो यज्ञासग्रस्थातो यत्याहुरिन्द्रस्य वा एषा यज्ञया तनोयद्यज्ञस्तामेव तद्यजन्ति यदेवम् वेदोपैनम् ृतयो निलेभि घृतम् पीत्वा मधुचारुकव्यम् पितेव पुत्रमभिरक्षतादिमम् आवृश्च देवा एतद्यजमानोऽन्येभ्याम् यदेनजोऽश्रुतम् कृत्याधान्यत्रामभृथमयेत्या युद्धाग्ने हविषोजुषाणयित्रमभृथमवेष्टम् जुहुयादाहुद्यैवेनौ शमयदिनार्थिमार्च्छति यजमानो यत्कुशेदमप्रदेत्तम् मयि येन यमस्य बलिना चरामि यैव सन्निरवदये तदेतत्तदग्ने अरुणो भवामि विश्वलोपविश्वदामस्य त्वासञ्जुहोमिद्धादेको हुतादेकः समसनादेकः तेन कृण्वन्तु भेषजगम् सदस्वहो वरेण्यम् अयन्नो नभसा पुरःसग्रस्फानो अभिरक्षतो गृहाणामसमर्थे बहवो नो गृहा असन् सत्तन्नो नभदस्पदवोर्जन्नो धेरि भद्रया पुनर्ना नष्टमाकृधि पुनर्ना हरिमाकृधि न
ేవర్గస్ఫానసహస్రపోషస్ేషిచేసనోరాష్ట్రాజ్యానికం రాజస్పోషకం సువీర్యకం సంవత్సరేనాగస్పస్తిం అగ్నిర్వామయమీకుమాదత్తేషేర్వేదర్గస్నాయుతమపౌష్య ప్రజాగ్రీవబద్ధమైన మముష్మల్లోకేణేకేరకుసీదమ ప్రజేత్తంబీపౌషీమంకుసీదం నిరవదాయాస్వర్గం లోకమేది విశ్వమిభజలేదంజలినాసక్తోహం ప్రావ్యేజుభుజాదేషమాగ్నిర్వే ేష్మానోయత్పదాభ్యస్తగేవైనగ్గస్పదయత్యన్హా విధాన్యామేకాష్టకాయామపో పంచతుశ్శలాపం పక్వా ప్రాతరేతేన కక్షముపౌషపుణ్యసమం భవతి యదిహరి పాపసమేతేన హస్మపాఠయః పురా విజ్ఞానేన దీర్ఘసత్రముపయంతి యో వా ఉపశ్రేష్టారముపశ్రోతారమనుఖ్యాకారం విద్వాన్ేతమముష్మల్లోక ూర్తేన గచ్చతేర్వా ఉపద్రష్టా వాయుపశ్రోతాదిత్యోనుఖ్యాతాయం విద్వాయమముష్మల్లోకయుష్టా పూర్తేన గచ్చతేజం నోనభదా పురగిత్యాగ్నిర్వే నభదా పురోగ్నిమేవ దదాహైతన్మే గోపాయేతి సత్వం నోనభదస్పద ఇత్యాహ వాయుర్వే నభదస్పతిర్వాయుమేవ దదాహైతన్మే గోపాయేతి సర్గస్ఫానేత్యాహాసౌ వా ఆదిత్యో దేవ సర్గస్ఫానాదిత్యమేవ దదాహైతన్మే గోపాయేతి ఏతయ్యవానం పరిబోదామి తేన క్రీడంతేశ్చరద ప్రియేణ మానశ్శాప్తజనుషాదుభాగారాయస్పోషేణ సమిషామదేమ నమో మహిమ్న ఉదగక్షుషే మరుతాం పితస్తదహం గృణామి అనుమన్యస్వేదాయమతిష్టం దేవానామిదమస్తహవ్యం దేవానామేష ఉపనాహ ఆసీదపాంగర్భవోషధే సున్యక్తః సోమస్య ద్రప్సమవినేత పూషాభ్యన్నద్రిలభవత్పదేషాం పితావత్సానాం పతిరగ్నిజానామథో పితామహతాంగర్గరాణాం వత్సో గిరాయ ప్రతిపేయోష ఆవిక్షామస్తు ఘతమస్య నేతః ృణతరాజ్యాగత్వాగంహవంతమరుత స్వర్గా బష్పం క్షత్రస్తకుభిశిశ్రయాణస్తోనముగ్రో విభజావసూనిష పశునా యజతేజస్తేతాని క్రియంతకేష హత్వే సమృద్ధేన యజతేజస్తేతాని క్రియంతే సూర్యో దేవోదిభ్యో ధాతా క్షత్రాయ భాగః ప్రజాభ్యః బృహస్పతి స్వా ప్రజాపతగే జ్యోతిష్మతేంజుహోతుస్తే హరితో గర్భోథో యోనిరిహిరణ్యగీ అంగాన్యకృతాయస్తేతాం దేవైః సమజీగమం ఆవర్తనవర్తయని నివర్తనవర్తయేంద్రనర్దబుదా భౌమ్యాశ్చతస్రః ప్రతిశస్తాభిరావర్తయా పునః విదేభిణ్యో విమాతరం చ పుత్రం చ విగర్భం చలాయిత బహిష్టే అస్తు బాలితి ఉరుద్రప్సో విశ్వలోపయుందః పవమానో ధీర ఆనంద్యగర్భం ఏకపదే ద్విపదే త్రిపదే చతుష్పదే పంచపదే షట్పదే సప్తపద్యష్టాపదే భువనాను ప్రసతాగ స్వాహా ేమస్ేహరిప్రియమింద్రా బృహస్పతి ముగ్ధం మదశ్చే అయం వాం పరిషిక్షతే సోమ ఇంద్రా బృహస్పతి చారుర్మదాయీతయే అస్మే ఇంద్రా బృహస్పతి హరింధత్తగుంశలగ్నినం అశ్వావంతకం సహస్రిణం బృహస్పతిర్నః పరిపాదు పశ్చాదోత్తరస్మాదధారధాయో ఇంద్రః పురస్తాదుమధ్యతో నః సఖాసఖిభ్యో పరిపః కృణోతు విదేవిష్పద్వాదజూతాసో అగ్నే భామాసశ్రుతే శుచయశ్చరంతి త్వరిం రక్షాసో దివ్యానవగ్భావనా వనంతి ఘతారుజంతః
कामग्ने मानुषे रीडते विशोहोत्राविधम् विविचिकम् रक्तधातमम् गुहासन्दकम् सुभग विश्वदर्शनम् तु विष्पणसकम् श्रीरङ्गदर्श्यम् धाता तुदातुनो नलिमीशानो जगदस्पतिः स नः पूर्णेन वावनत् धाता प्रजाया पुतरायीशे धातेदम् विश्वम् भुवनम् जजान धाता पुत्रम् यजमाना यदाता तस्माहव्यम् कृतवद्विधेम धाता ददातुनो रयिम् प्राचीम् देवातुमक्षिताम् वयम् देवस्य धीमहि सुमतिम् सत्यराधसः धाता ददातु दासुषेवसो निप्रजाकामाय मेधुषे द्रोणे तस्मै देवामृताः संयन्ताम् विश्वे देवासो अदितिः सजोषाः अनुनोद्यानुमतिर्यज्ञम् देवेषु मन्यताम् अर्घ्यश्च हव्यवाहनो भवताम् दासुषेमयः अन्वितनुमते त्वम् मन्यासे सञ्चनः कृधि कर्ते दक्षायणो हि न प्रणायोगंषितारिषः अनुमन्यतामनुमन्यमाना प्रजावन्तकम् रयिमक्षीयमाणम् तस्यैव यगम् हेणसिमापि भोमसानो देवी सुहभाशर्म यच्छतु यस्यामिदम् प्रतिशिगद्भिरोचतेऽनुमतिम् प्रतिभूषन्त्यायवः यस्या उपस्थमुर्वन्तरिक्षगुंसानो देवी सुखभाशर्म यच्छतु राकामहगुम् सुभवागुम् सुष्कृतिभुवेषणोतनः सुभगाबोधतुत्मना सेव्यक्तपस्वोच्चाच्छिद्यमानगादुरातु वीरगुम् सददाय मुख्यम् यास्ते रागेषु मदयः सुपेश सोजाभिर्ददासि दासुषेवसूनि ताभिर्नो अद्य सुमना उपागहितास्तमोषम् सुभगेरणा श्रीबालिकासु वाणिः कुहो भागम् सुभगाहम् विद्मनापदमस्मिनि यज्ञे सुभवाहम् जोहवीमि सा नो ददातु श्रवणम् पितृणाम् तस्यास्ते देवि हविषा विधेम कुहोर्देवानामृतस्य पत्नी हव्या नो अस्य हविषश्चिकेतु सन्दासुषे किरतु भोरि वामगुम् रायस्पोषम् चिकितुषे दधातु ॐ दिवानेकस्य यज्ञरुद्धदेयस्य हविरतिरिच्यते सूर्यो देवोऽधिविषद्धरित्याह बृहस्पतिना देवाश्च प्रजापतिना यज्ञस्य व्यर्थमपि वपदिरक्षागुम् दिवानेतत्पशुगुम् सजन्ते यदेकदेवत्य आरब्ध भोजान्भवदेयस्यास्ते हरितो गर्भयित्याह देवत्रैवीना गमयतिरक्षतापहत्या आवर्तनवर्तयेत्याह ब्रह्मणेवैनमावर्तयदिविदेभिरद्गतकलीमित्याह यथा यजुदेवेन्द्रसुरद्रप्सो विश्वरो वयन्द्रित्याह प्रजावे पशुवयन्द्रः प्रजयैवैनम् पशुभिः समर्थयति दिवम् वै यज्ञस्य व्यर्थम् गच्छति पृथिवीमतिरिक्तन्तव्यन्न शमनेनाख्यमाख्येद्यजमानो महेद्यौ पृथिवी च नैत्याहद्या वा पृथिवेद्यामेव नैज्ञम् च व्यर्थम् चातिरिक्तम् च शमयिना ेनमानोभस्मनाभिनमोहनिष्वकारत्यासो अनयोर्वानयगर्भो देवेण दधादिगतभद्येतद्रेदयेद्यन्नावद्ये पशोरालब्धश्च नावद्येत् पुरस्तान्नाभ्यान्यदभद्येदुपरिष्टादन्यत् पुरस्तान्नेनाभ्ये प्राणमुपरिष्टादपानो यावानेव पशुस्तस्यावद्यते विष्णवेशुभिष्टाय यज्ञे यज्ञस्याधरिच्छते यः पशो भोमाया पुष्टस्तद्विष्णस्य विष्टोऽतिरिक्त एवातिरिक्तम् दधात्यतिरिक्तस्य शान्त्या अष्टाप्रोढिरण्यम् दक्षिणाष्टापतेनवमः पशोहात्या अन्तरकोशमुष्णे शेखाभिष्ठितम् भवत्येवमिवधि पशोर्भविवधर्मेव माकम् समिवास्थिमयावानेव पशुस्तमात्मावरुन्धेयस्यैना यज्ञ प्रायश्चित्य क्रियतयिष्टावधीयाम् भवति आवायो भूषसुति वा उपनस्सहस्रम् ते नियतो विश्ववार उपो ते अन्धो मद्यमयामि यस्य देवदधिषेपोः वपेयम्
आकोप्येत्त्वा कामायत्त्वा समुधेत्त्वा किक्किडाते मनः प्रजापतये स्वाहा किक्किडाते प्राणम् वायवे स्वाहा किक्किडाते चक्षः सूर्याय स्वाहा किक्किडाते श्रोत्रम् जावा पृथिवेभ्यः स्वाहा किक्किडाते वाचकम् सरस्वत्ये स्वाहा त्वम् तुरीया वशिनी वशासि सहृद्यत्वा मनसा गर्भाशयत् वशात्त्वम् वशिने गच्छ देवान् सत्याः सन्त यजमानस्य कामाः अजाशिरयिष्ठा पृथिव्यागुंसीरोर्ध्वान्तरिक्षमुपतिष्ठस्पदिविते बृहद्भाः तन्तम् तन्वन्दजसो भानुमन्विः ज्योतिष्पदः पथो रक्षधिया कृतान् अनुर्बणम् वयतजोगुपामपोमनर्भवजनजादैर्व्यञ्जनम् मनसो हविरति प्रजापतेर्वर्णो गात्राणान्ते गात्रभाजो भूयास्मा इमे वे सहास्तान्ते भाजव्यभाप्ते गर्भमदधान्तकम् स्वभप्राजनयदग्निरग्रसरसयनम् प्रजापतिना वेगमष्टाकपालमपश्यत्तन्निरवभत्ते नैवैनामग्नेरधिरग्नेन तस्मादप्यञ्जदेवत्या मालभमानाग्नेयमष्टाकपालम् पुरस्तान्निर्भवेरग्नेरेवैनामधिनिष्क्रीयालभते यद्वायव्यभात्तस्माद्वायव्यः इति मे गर्भमदधाथ तस्माद्या वा पृथिव्या यत्सोमप्राजनेदग्निरग्रतस्मादग्ने सोमीजायतनयोगवदत्तस्मात् सारस्वती यत्प्रजापतिरग्नेरधिरग्रीणः तस्मात् प्राजापत्या सा वा रेखा सर्वदेवत्या यदजावसा वा गद्या बालभेदभूतिनामो भायुर्वै क्षेपिष्ठा देवता वायुमेव स्वेन भागधे जेनोपधावधिवैनम् भूतिम् गमयति द्या वा पृथिव्या बालभेदकृषमाणः प्रतिष्ठा कामोदिमयेव स्मै पर्जन्यो वर्षदिव्यस्यामोषधयो लोहन्ति समर्थकमस्य सस्यम् भवत्यग्ने सोमीयाबालभेदयः कामयेतान्नवानन्नादस्यामित्यग्निनैवान्नमवरुन्धे सोमेनान्नाद्यमन्नवानेवान्नादो भवति सारस्पति बालभेदयेश्वरो वाचोपदितो सन्वागन्नवदे द्वाद्वै सरस्पति सरस्वतीमेव स्वेन भागधे येनोपधावति सैवास्मिन् वाचम् दधाति प्राजापत्या बालभेदयः कामयेतानभिजितमभिजयेन विधि प्रजापतिः सर्वा देवता देवताभिरेवानभिजितमभिजयति वायव्ययोपाकरोति वायोरेवेणामवरुध्यालभत आगोहते त्वा कामायत्वेत्याह यथा यजुरेवेतत्किक्किराकारम् जहोति किक्किराकारेण्याः पशवोरमन्ते प्रारण्याः पदन्ति यत्किक्किराकारम् जहोति ग्राम्याणाहम् पशूनाम् धृत्ते मलिजग्नौ क्रियमाणे जहोति जीवन्ते मे वेनागम् सुभग्नम् लोकम् गमयति त्वम् तुलीया वशिनी वशादेत्याह देवत्रैवैनाङ्गमयति सत्याः सन्त यजमानस्य कामानित्याहैषवे कामो यजमानस्य यदनार्थमुदुरङ्गच्छति तस्मादेवमाहाजाशरयिष्ठेत्याहैष्वे वैनाम् लोके सुप्रतिष्ठापयति जीविते बृहद्भात्याः सुवर्गदेवास्मै लोके ज्योतिर्दधातन्तम् तन्वन्दजसो भानुमन्वेत्या हेमानेवास्मै लोकान् ज्योतिष्पदकरोत्यनुर्भणम् वयदजोगुभामपयुत्याहयदेव यज्ञमुल्पनम् क्रियते तस्यैवैषाशान्तर्मनुर्भवजनगादे व्यञ्जनमित्याह मानव्यो वै प्रजास्तारेवाद्या कुरुते मनसो हविरथेत्याह स्वगादृत्ते गात्राणान्ते गात्रभाजो भोजास्मेत्याहाशिषमेवे कामाशास्ते तस्यैवानेतस्याकमेवाधेवयजनम् यदा लब्धायामभ्यो भवति यदा लब्धायामभ्यस्यादप्सु वा प्रवेशरे सर्वाम् वा प्राश्च
प्रवेशयेद्यज्ञवेशसङ्कुर्यात्सर्वमेव प्राश्चीयायिन्द्रियमेवात्मन्धत्ते सा वा नेषात्रयाणामेवावरुद्धा सहस्रघातिना गृहमेधिनस्तगेवैतयायजेषामेवेषाप्ता चित्तम् च चित्तश्चाको पञ्चाकोतिश्च विज्ञातम् च विज्ञानम् च मनश्च शक्वरेश्च दर्शश्च पूर्णमासश्च बृहच्च रसन्तरम् च प्रजापतिर्जानीन्द्राय कृष्णे प्रागच्छदुग्रः प्रधनाद्यस्मैभिः समनमन्त सर्वाः स उग्रस्य हिरव्यापभूव देवासुराः संयत्तासन् स इन्द्रः प्रजापतिमुपाधा भक्तस्मागेताञ्जयान् प्रायच्छत्तान ततो वै देवा असुरान च गणगदजगन्तज्जगानाम् जयत्वज्ञस्पर्धमाने नैते होतव्या जगत्येवताम् प्रदनाम् अग्र्भूतानामधिपतिः समाहत्विन्द्राज्येष्ठानाः यमः पृथिव्या वायुरन्तरिक्षस्यतो यो दिवश्चन्द्रमानक्षत्राणाम् बृहस्पतिर्ब्रह्मणा मित्रः सत्यानाम् वरुणोपागम् समुद्रस्वत्यानामन्नगुंसाम्राज्यानामधिपति तन्मावत सोमवोषधीनागुं सविता प्रसवानागुं रुद्रः पशूनाम् तष्टारोपाणाम् विष्णुः पर्वतानाम् मरुतो गणानामधिपतयस्ते मावन्त पितरः पितामहाः परेवरे तदास्तदामहाजिहमावता अस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्याम् पुरोधायामस्मिन् कर्मन्नस्याम् देवहोत्याम् देवाय यद्यज्ञे कुर्वदसुरा कुर्वदते देवागेतानभ्यातानान पश्यन्तानभ्यातन्वदयद्देवानाम् कर्मासीताध्यलजद्यलसुराणाध्यलयेन कर्मणेत्से तत्र होतव्या रुद्रात् देवतेन कर्मणा यद्विश्वे देवाः समभरम् तस्मादभ्यातानावैश्वदेवाय प्रजापतिर्जगान् प्रायच्छत्तस्माज्जगाः प्राजापत्यायद्राष्ट्रमादरतद्राष्ट्रभृदायो राष्ट्रभर्तन्ते देवा अभ्यादाने सुरानभ्यातन्वदयेरजयन्राष्ट्रपद्भिराष्ट्रमादरदयद्देवा अभ्यादाने सुरानभ्यातन्वदरभ्यादानानामभ्यादानत्वं यज्जगेरजयन् तज्जगानाञ्जयत्वं यद्राष्ट्रपद्भिराष्ट्रमादरतद्राष्ट्रभृदायो राष्ट्रभर्तन् ततो देवा अभवन् परासुराय भ्रातृव्यवान् स्यात् सकेताम् जुहुयादभ्यादानेरेव भ्रातृव्यानभ्यातनु ते जयेर्जयति राष्ट्रबुद्धे राष्ट्रमादत्ते भवत्यात्मनापराभ्रातृव्यो भवति गर्गन्धर्वस्तस्य ओषधयाक्षरसमोर्जो नाम स इदम् ब्रह्मक्षत्रम् पालुता इदम् ब्रह्मक्षत्रम् पान्तस्मै स्वाहाताभ्यस्वाहासंहितो विश्वदामासौर्यगन्धर्वस्तस्य मरीचयाक्षरस आयुवस्य सम्यः सौर्यरश्मिश्चन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यप्सरसो वेगुर्यो भुज्यस्व वर्णो यज्ञो गन्धर्वस्तस्य दक्षिणाप्सरसस्तवा प्रजापतिर्विश्वकर्मा मनोगन्धर्वस्तस्य सामान्यप्सरसो वह्नगैषो विश्वव्यधामातो गन्धर्वस्तस्याभोप्सरसो मुदा भुवनस्य पते यस्तदुपरि गृहादिहत स्वाज्यानिगौडायस्तोषकम् सुवेद्यकम् संवत्सरेणागस्वस्त्यम् परमेष्यधिपतिर्मृत्युर्गन्धर्वस्तस्य विश्वमप्सरसो भुवस्सुक्षुभद्रगत्सुभर्वान् पर्जन्यो गन्धर्वस्तस्य विद्युतोऽप्सरसो ऋतो दूरेः जलमृणयो मृत्युर्गन्धर्वस्तस्य प्रजाप्सरसो भीरुष्टारुक्रमणकाशी कामो गन्धर्वस्तस्याधगोदशोदयन्ते नाम इदम् ब्रह्मक्षत्रम् पाता इदम् ब्रह्मक्षत्रम् पास्मै स्वाहाताभ्यस्ताहासनो भुवनस्य पदे यस्तदुपरि गृहाय च पुरब्रह्मणे स्मै क्षत्रायमुखिधर्म यच्छ
राष्ट्रकामायोधव्या राष्ट्रम् वै राष्ट्रभृतो राष्ट्रेणैवास्मै राष्ट्रमवरुन्धे राष्ट्रमेव भवत्यात्मनयोधव्या राष्ट्रम् वै राष्ट्रभृतो राष्ट्रम् प्रजा राष्ट्रम् पशवो राष्ट्रम् यच्छेष्ठो भवति राष्ट्रेणैव राष्ट्रमवरुन्धे वसिष्ठः समानान् भवति ग्रामकामायोधव्या राष्ट्रम् वै राष्ट्रभृतो राष्ट्र ंसजाता राष्ट्रेणैवास्मै राष्ट्रकंसजाता न वरुन्धे ग्राम्येव भवत्यधिदेवनेनोत्यधिदेवनेवास्मै सजाता न वरुन्धे तेणवरुद्धा उपतिष्ठन्ते रसमुखभोजस्कामस्य होधव्यावोजो राष्ट्रभृतवोजोरसवोजसैवास्मावोजो वरुन्धवोजस्यैव भवति यो राष्ट्रानुपभूतस्यास्मै होधव्यायावन्तस्य ्रूयाद्युम्भमिति राष्ट्रमेवास्मै नद्याहुतयो वा एतस्याकृत्कार्यस्य राष्ट्रम् न कल्पते स्वर्थस्य दक्षिणम् चक्रम् प्रवर्कनाडीमभिजुहुयादाहुतेरेवास्य कल्पयति तास्य कल्पमाना राष्ट्रमनुकल्पते सङ्ग्रामे संयत्ते होतव्या राष्ट्रम् वै राष्ट्रभृतो राष्ट्रे खलु वागेते व्यायच्छन्ते जे सङ्ग्रामकम् संयम् जयस्य पूर्वस्य जग्पदि सगे भवति जयगजरम् सङ्ग्रामम् महाद्युगयित्वा भवत्यङ्गारायेव प्रतिवेष्टमाना मित्राणामस्त सेनाम् प्रतिवेष्टयन्ति उन्माद्ये तस्मै होतव्या गन्धर्वा सरसोमाने तमुन्मादयन्ति उन्माद्यत्येते खलु वे गन्धर्वा सरसो यत्राक्रभृतस्तस्मै स्वाहाताभ्यस्वाहेति जुहोति ैनाश्वत्थ प्राक्षयितेद्म भवत्येते वेगन्धर्वासाम् गृहास्वरेवैनायतने शमयत्यभिजरता हृदिलोमकम् होतव्याः प्राणानेव प्रतीतः प्रतियोदितम् ततो येन केन च स्तृणुते सकृतगिरिणे जहोदिप्रदरे वै तद्वा अस्मैनन्दनृत्याग्राहयति यद्वाचः क्रूरम् तेन वषक्करोति वाचकेवैनम् क्रूरेण प्रवृष्टति ताजगाद्यमाच्छति यस्य कामयेतान्नाद्यमानदीयेति तस्य सभायामुत्थानो निपद्य भुवनस्य पदगिरि तृणानि सङ्गृह्णेय प्रजापतर्वे भुवनस्य पदः प्रजापतिनैव स्यान्नाद्यमादत्त इदमहमुष्यामुष्यायनस्यान्नाद्यगोहरामेत्याहान्नाद्यमेवास्य हरति षड्भज हरति षड्वास्तपः प्रजापतिनैवास्यान्नाद्यमादायत्तवोः स्वानु प्रयच्छन्ति गोध्येष्टबन्धर्वभूतस्यात्तग्रस्थदेवसाय्य ब्रह्मोदनम् चतुःशरावम् भक्त्वा तस्मै होतव्या वष्मवे राष्ट्रभृतो वष्मस्थलम् वष्मदेवेण वष्मसमानानाङ्गमयति चतुःशरावो भवति ऋक्षेण प्रतिष्ठति क्षीरे भवति ऋतमेवास्मिन् दधात्युद्धरति श्रदत्ताय सप्ष्मान् भवति मे ध्यत्वाय दत्तार आर्भेयाः प्राश्नन्ति दिशामेव ज्योतिर्जुहोति देविका गर्वे प्रजाकामश्छन्दागम् शिवे देविकाश्छन्दागम् शिव खलु वे पशुभजाश्छन्दाभिरेवास्मै प्रजाः प्रजनयति प्रथमम् धातारम् करोति मिथुनी एव तेन कलोक्त्यन्वेवास्मा अनुमतम् मन्यते राते राक पृथिवी वालीजनयति प्रजास्वेव प्रजातासु भुक्त्वा भाजम् दधा चेतानेव निर्वपे पशुकामश्छन्दागम् शिवे देविकाश्छन्दागम् शिव खलु वे पशवश्छन्दोभिरेवास्मै पशोन् प्रजनयति प्रथमम् धातारम् करोति प्रैवतेन भावयत्यन्वेवास्मा अनुमतिम् मन्यते राते राका पृथिवी वालीजनयति पशूनेव प्रजातान् कुह्वा प्रतिष्ठापयत्येतानेव निर्वपे ग्रामकामश्छन्दागम् शिवे देविकाश्छन्दागम् शिव खलु वे ग्रामश्छन्दोभिरेवास्मै ग्राममवरुन्धे मध्यतो धातारम् करोति मध्यतरे
कामस्य दधात्तेता एव निर्वपे जोगामया विच्छन्दागं शिवे देवि काच्छन्दागं सि खलु वारेतमभिमन्यन्ते यस्य जोगामयति छन्दाभिरेवेण मघतङ्करोति मध्यतो धातारं करोति मध्यतो वारेतश्चागत्तं यस्य जोगामयति मध्यतदेवास्य तेन कल्पयत्येता एव निर्वपे यज्ञानापनमेच्छन्दागं शिवे देवि छन्दागं सि खलु वारेतन्नोपनमन्ति यज्ञपनमति प्रथमं धातारं करोति मुखत एवास्मै छन्दागं सि दधात्युपेण यज्ञोऽनवत्येता एव नृन्दवेदी जानश्छन्दागं सुवेदेविकायातयामालेव खलु वारेतस्य छन्दागं सि यगे जानमुत्तमं धातारं करोत्युपरिष्टा देवास्मै छन्दागस्य यातयामान्यवरुन्धमुपैणमुत्तरो यज्ञानवत्येता एव निर्वभेद्यं मेधानापनमे छन्दागं सिवेदेविकाश्छन्दागं सि खलु वारेतन्नापनमन्त्रियं मेधानापनमहे प्रथमं धातारं करोति मुखत एवास्मै छन्दागं सि दधात्युपेणं मेधानवत्येता एव निर्वभेद्दृक्कामश्छन्दागं सिवेदेविकाश्छन्दागं सेव खलु मेच्छन्दोभिरेवास्मिन् ऋतं दधाति क्षीरे भवन्ति ऋतमेवास्मिन् दधति मध्यतो धातारं करोति मध्यतरेवेण कं ऋचोदधाति गायत्री वा अनुमतिस्तृष्टग्राका जगदेशने बाल्यनुष्टुः धातामषक्षादः पोर्णपक्षोरागापदपक्षः कुहोरमाभास्यासने बाले पौर्णमाश्च नमतिश्चन्द्रमा धाताष्टोपसभोष्टाक्षरा गायत्रेकादश रुद्रा एकादशाक्षराष्टद्वादशादित्या द्वादशाक्षरा जगति प्रजापदनष्टब्धातामषट्कारणेतद्वेविकाः सर्वाणि च छन्दागं सि सर्वाश्च देवतामषट्कारस्तायच्छः सर्वा निर्वपेदेश्वरागेणं पृथहो द्वे प्रथमे निर्व्यधातस्तृतीयं निर्वपे तथो देवोत्तरे निर्वपे तथेनन्न प्रदहं तथो यस्मै कामाय निरूप्यन्तेतमेवाभिरुपाप्नोति स्तोष्पदे प्रतिदानेत्यस्मान् स्वावेशो अनमेव भवानः यद्वेमहे प्रजितन्नो जुषस्वसन्नरेधिद्युपदेशम् चतुष्पदे स्तोष्पदे षड्मया सगुं सजाते सक्षेमहिरन्वगा गातुमत्याः आवह क्षेमभुतयो गेवर्णो योजम् पादस्वस्तिभिः सदा नः यत्सायं प्रादरग्निहोत्रं जहोत्याहुतेष्टका एव ता उपधत्ते यजमानोः रात्राणि वा एतस्येष्टकायाहिराग्निर्यत्सायं प्रादर्जुहोत्यहोरात्राण्येवाष्टकाः कृत्वोपधत्ते दशसमानप्रजुहोदसाक्षरा विराग्विराजमेवाप्येष्टकां कृत्वोपधत्तेऽथो विराग्येव यज्ञमात्मोदित्यश्चित् स्य भवति तस्माद्यत्तदिशोषित्वा प्रयाणितज्ञवास्त्ववास्त्वेव तद्यत्ततो वाचीनगो रुद्रः खलु वै वास्तोष्पतिर्गदहुत्वा वास्तोष्पतीयम् प्रयाणात् रुद्रयणम् भोत्वाग्यनोत्थाय हन्याद्वास्तोष्पतीयम् जुहोति भागधेनेनैवेन गं शमयति नार्तिमार्च्छति गजमानो यद्युक्ते जुहुज यथा प्रया ेवास्तावाहुदिञ्जुहोति तादृगेव तद्यदयुक्ते युहुयाक्षेम आहुदिञ्जुहोति तादृगेव तदहुतमस्य वास्त्वष्पते यज्ञस्यात् दक्षिणो युक्तो भवति सव्यो युक्तोऽथ वास्त्वष्पतेयम् जुहोत्युभयमेवाकर्मयवर्गमेवेन कं शमयति यदेकया युहुयाद्दर्व्यहोमम् कुर्यात् पुरोनुभाक्या मनोच्चयाद्रया जुहोति सदे भक्त्वा यद्भुत रुद्रम् ग्रहाणन्मारोहयद्यतपक्षाणान्यसम् प्रक्षाप्यप्रयागाद्यथा यज्ञवेशसंवादहनम् वा दातृगेव ददयन्ते यो निर्यत्ययेत्यरङ्गा समारोहयत्येष वा अग्नेर्यो निष्पगे वै नय्यो नौ समारोहयत्यथो
खल्वाहुर्यतरण्यासमारूढो नश्चेतनस्याग्निस्मीदे पुनराधेयस्याजलिगाते अग्नेयज्ञातनोऽष्टये ह्यारोहेत्यात्मन् समारोहयते यजमानो वा अग्नेर्यो निष्पायामेवैनय्योऽन्यागम् समारोहयते त्वमग्ने बृहद्वयो दधादिदेवदाशुते कविर्गृहपदर्यवाहव्यवानग्निरजरः पिता नो विभर्विभावादृशीको अस्मे सुकार्हपत्याः समिषोदिरेष्यस्मद्रियक्षम्यमेः श्रवागुंसि पञ्चसो मनोमसो जीवा त्वम् नमरामहे प्रियस्तोत्रो वनस्पतिः ब्रह्मा देवानाम् मधवेक्षवेनामधर्मविप्राणाम् महिषो मृगाणाम् शेनागृद्धानागस्तधिकर्मणानागुंसामः पवित्रमत्ते जले भन्ने आ विश्वदेवकम् सत्पदिकम् सोक्ते हत्यावृणीमहे सत्यसमगम् सवितारम् आ सत्येन रजसा वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्यकेन सुविदारसेना देवो जातु भुवना विपश्यन् यथा नो अतिचिक्करत्वश्वेनर्भ्यो यथा गवे यथा तोकाय रुद्रियम् मानस्तोकेतनयेमानायुषिमानो गोषुमानो अश्वेषुदीर्षः वीरान् मानो रुद्रभामितोऽवधीर हविष्मन्तो नमसा विधेमते उदप्रणो नवयो रक्षमाणावापदतो अभ्रियस्तेव घोषाः निर्भजो नोर्मजो मदन्तो बृहस्पतिमभ्यर्का अनावन् हव्यंसैलिपतकिभिर्वावदद्भिरस्मन्मयानिनः्यस्यन् बृहस्पतिरभिगणिकृतर्गादृप्रास्तोदृच्छ विद्वाम् अगायन् येन्द्रसारजगम् रयिकम् सहित्वानगम् सदासहम् वैशिष्ठमूतये भरा प्रससाहिषे पुरुहोदशत्रोऽन्येष्ठस्ते सुष्मैह राजरस्तो इन्द्राभरदक्षिणे नामसो निपतिः सिन्धो नामसि देवतीनाम् त्वकम् सुतस्य पीतये सद्यो वृद्धो अजायथाः इन्द्रज्येष्ठ्याय सुक्रतो भुवस्त्वमिन्द्रब्रह्मणा महान् भुवो विश्वेकसवनेषु जिग्निनः भोदेकश्च होत्रो विश्वस्मिन् भरे ज्येष्ठश्च मन्द्रो विश्वजलिषणे मित्रस्य जलिषणेश्रमो देवस्य सानसिम् सत्यम् चित्रश्रवस्तमम् मित्रो जनाने घातयति प्रजानम् मित्रो दाधारपृथिवे मुदद्याम् मित्रः कृष्टेर्णमिषाभिजष्टे सत्याय हव्यम् कृतवद्विधेम प्रथमित्रमर्तो अस्तु प्रयस्वानियस्त आदित्यशिक्षति व्रतेन न हन्यतेन जीयते त्वतो नैनवगुम्भो अस्मात्यन्तितो न दूरात् यच्छिद्धिते विशो यथा प्रदेववरुणम् व्रतम् मेमधिद्यविद्यवि यत्किञ्चेदम् वरुणदे व्यजनेऽभिद्रोहम् मनुष्याश्चरामसि अजित्ते यत्तमधर्मायुयोऽभिमानस्तस्मादेन सो देवदीर्षः कितवासो यद्रिपुर्नदेवि यद्वाघा सत्यमुदयन्न विद्मा सर्वाताविश्यसि देवदेवाधाते स्यामवरुणप्रियासः ॐ पूर्णा पश्चादपूर्णा पुरस्तादुन्मध्यतः पौर्णमासीजिगाय तस्याम् देवा अधिसम्वसन्तमुत्तमेनाकैहमादयन्ताम् यत्ते देवा अदधुर्भागधे यममाभास्ते सम्वसन्तो महित्वा सानो यज्ञम् पिपृथिविश्वमारे रयन्नो धेयु सुभगे सुवीरम् निवेशये सङ्गमने वसूनाम् विश्वारूपाणि वसोऽन्यावेशयन्ति सहस्रपोषकम् सुभकारणासा नः गण्वत्यसा संविधाना अग्ने सोमो प्रथमो वीर्येण वसोऽहम् रुद्राणाभित्या निहकिन्वदम् माध्यगम् विपोर्णमासम् युषेथाम् ब्रह्मणा वृद्धौ सुकृतेन सातावथास्मभ्यगम् सह वीरागम् प्रयन्निगच्छतम्
आदित्याश्चाङ्गिरसश्चाग्निनादशतेदर्शपोर्णवासो प्रयेक्षन्तेषामङ्गिरसा निरुक्तकम् हविरासीदृशादित्यागेतौ होमावपश्यन्तावजुहवस्ततो वैकेतर्शपोर्णमादपोर्वालभन्तदर्शपोर्णमासा वालभवानगेतौ होमो पुरस्ताज्जुहुय साक्षादेव दर्शपोर्णमासा बालभते ब्रह्मवादिना वदन्ति सत्त्वैतर्शपोर्णमासा बालभेदगेन योरनु लोमम् च प्रतिलोमम् च विद्याभित्यमाभास्यायामूर्धम् तदनु पौर्णमास्ये प्रदेशेनम् तत्प्रतिलोमम् यत् पौर्णमासे पौर्वा बालभेद प्रतिलोममेना बालभेदामुपक्षीयमाणमन्वपक्षीयस्पतौ होमो पुरस्ताज्जुहुयालमाभास्यावेधरस्पत्यनुनोममेवैनाबालभतेमुभाप्यायमानमन्वाप्यायतज्ञावैष्टवमेकादशकपालम् पुरस्तान्निर्वपेत् सरस्वत्यैरगम् सरस्वते द्वादशकपालम् यदा भवत्यग्निर्वै यज्ञमुखम् यज्ञमुखमेवर्थिम् पुरस्ताभ्यत्ते यद्वयेष्टवो भवति यज्ञो वैवेष्टयज्ञमेवारभ्य प्रदमते सरस्वत्ये जलद्भवति सरस्वते द्वादशकपालो मा भास्यावे सरस्वते ओर्णमासः सरस्वान्ताक्षाधारभद्राभ्याभ्यान् द्वादशकपालः सरस्वते भवति विषहत्ताय प्रजा सदौगावो दक्षिणा समध्यये ऋषयोगायन्द्रम् प्रत्यक्षम् नापश्यन्तम् वसिष्ठः प्रत्यक्षमपश्यत्सोऽब्रवीत् ब्राह्मणम् ते वक्ष्यामि यथा तत्पुरोहिताः प्रजाः प्रजनिष्यन्ते समेतरे ऋषभ्यो वा प्रवोचयतिस्मानेतान् सोमभागानब्रवीत् ततो वसिष्ठपुरोहिताः प्रजाः प्राजायन्तस्माद्वासिष्ठ ब्रह्मा कार्यः प्रैव जायते रश्मिरधिक्षय ्याह देवा वेक्षयो देवेभ्यदेव यज्ञम् प्राह प्रेतिरसि धर्मायत्वा धर्मम् जन्मेत्याह मनुष्या वे धर्मा मनुष्येभ्यगेव यज्ञम् प्राहान्विदरसि वेत्त्वा जिवम् जन्मेत्याहैभ्यगेव लोकेभ्यो यज्ञम् प्राह विष्टम् भाजवृष्टे त्वा वृष्टिम् जन्मेत्याह वृष्टिमेवावरुन्धे प्रवास्ति न वासे त्याहमिथनत्वा योषिकशिवसभ्यस्तावसोऽहम् जन्मेत्याहाष्टौ वसव एकादश रुद्रा द्वादशादित्या एतावन्तो वे देवाश्चेभ्य एव यज्ञम् प्राहौ जोषि पितृभ्यस्तापुत्रेण जन्मेत्याह देवा देव पितरेण न सन्तनोदितन्तरसि प्रजाभ्यस्त्वा प्रजा जन्मेत्याह पितरेणेव प्रजानसन्तनोदिपुरनाशाटसि वसभ्यस्तावजोन् जन्मेत्याह प्रजा एव वशोन सन्तनोतिरेव दस्योषधेभ्यस्तौषधे जिन्वेत्याहौषधेष्वेव वशोन् प्रतिष्ठापयत्यभिजितसि युक्तग्रामे द्रायत्वेन्द्रम् जिन्वेत्याहाभिजित्या अधिपजरसि प्राणायत्वा प्राणम् जिन्वेत्याह प्रजा स्वेव प्राणान् दधाति प्रवृतसि प्रवृतसेत्याहमिषणत्वाय सकम् रोहोदि रोहोदेत्याह प्रजात्यैव सुको सुपेशस्थिरसिमस्यष्टिरसेत्याह प्रतिष्ठित्यै अग्निना देवेन प्रतनादिगामिका यत्रेण छन्दसा त्रिवृता स्तोमेन रसन्तरेण साम्नामषट्कारेण पत्रेण पूर्वजान् भ्रातुर्व्यानधरान् बाधगाम्यवीनान् बाधे प्रत्येनान्वधेऽस्मिन् क्षयेऽस्मिन् भूमिलोके योऽस्मान् द्वेष्टियम् च वयम् दृष्ट्वा विष्णाः क्रमेणात्येनान् क्रामामीन्द्रेण देवेन प्रतनादिगामित्रैष्टभेन छन्दसा पञ्चदशेन स्तोमेन बृहता साम्नामषट्कारेण वज्रेण सहजान् विश्वेभिर्देवेभिः प्रतनादिगामि जागरेण छन्दसा सप्तदशेन स्तोमेन वामदेवेन साम्नामषट्कार वज्रेणापरजानिन्द्रेण सहिलो वयगुं साधक्यामपदम् यतः घनन्तो वृत्राण्यप्रति यत्ते अग्ने तेजस्ते नाहम् तेजस्वी भूयासं यत्ते अग्ने वर्चस्ते नाहम् वर्चस्वी भूयासं यत्ते अग्ने हरस्ते नाहगुं हरस्वी भूयासम्
ఏదేవాయజ్ఞహనో యజ్ఞముష పృథివ్యామధ్యాసతే అగ్నిర్మాతేభ్యో రక్షతు గచ్చేమ ఆగన్మమిత్రరుణావయ్యాత్రీణ భాగో ఇవయో అస్తి ఆగం గ్రంథానా సుకృతే పృష్టే అధిలోచనే దివ ఏవాయజ్ఞహనో యజ్ఞముషోంతరిక్షేభ్యాసతే వాయుర్మాతేభ్యో రక్షతు గచ్చేమ సుకృతో వయమ్ యాస్తేరాత్రే సమిదద్దేవగానేరంతరాధ్యావా పృథివీ భియంతి గ్రహేశ్చ సర్వైః ప్రజగాన్వగ్రేషు మోరుహాణాస్తరతారజాగుంసి ఏ దేవా యజ్ఞహనో యజ్ఞముషో దివ్యధ్యాసతే సూర్యో మాతేభ్యో రక్షతు గచ్చేమ సుకృతో వయమ్ ఏనేంద్రాయ సమభర పయాగస్యుత్తమేన హవిషా జాతవేద తేనాగ్నేత్తమృతబద్ధేవంసజాతానాగశ్రేష్ఠ ఆధేన యజ్ఞహనో వై దేవాయజ్ఞముషః సంతి తరేషోకేష్పాసద ఆదదానావిమర్థానాయోదాదయోజేతస్య ఏ దేవాయజ్ఞహనః పృథివ్యామధ్యాసదేయే అంతరిక్షేయే దివిత్యా హేమానేవ లోకాగస్థేత్వా సకృతస్తమశః సువర్గం లోకమేత్యమవేశో మే దేజానాద్దేవతాశ్చ యజ్ఞశ్చక్రామంత్యాజ్ఞేయం పంచకపాలముదవసానీయం నిర్వపేరజ్ఞః సర్వా దేవతాః పాంతో యజ్ఞో దేవతాశ్చైవ యజ్ఞం చావరుంధే గాయత్రో వాగ్నిర్గాయ ప్రచ్ఛందాస్తాకపాలక్కార్యోష్టాక్షరాగాయత్రీ గాయత్రోగ్నిర్గాయప్రచ్ఛందాస్వేనైవేనఛందసామర్థయతి పంక్తౌయాజ్జానుపాక్యే భవతః పాంతో యజ్ఞస్తేనైవ యజ్ఞాన్నైతి।